అభంగుర విభూతిర్నస్తరంగయతు మంగళం పారావార పయో విశోషణకళా పారీణ కాలానల జ్వాలాజాల విహారహారి విశిక వ్యాపార ఘోరక్రమ సర్వావస్థ సకృత్ప్రపన్న జనతా సంరక్షణైకవ్రతి ధర్మో విగ్రహవాన్ అధర్మ విరతిం ధన్వీ సతన్వీతనః. నమస్సభాయై శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య అవాప్త సమస్తకామస్య ఆర్తత్రాణపరాయణస్య ఆశ్రితవత్సలస్య ఆశ్రితరక్షకస్య ఆనందనళినివాసినః శ్రీవేంకటేశ్వరస్య పదపాథోజసన్నిధౌ విరాజమానే సురభారత్యాః ప్రేయో గృహాయమాణే అస్మిన్ రాష్ట్రీయ సంస్కృత విశ్వవిద్యాలయే కేంద్ర సాహిత్య అకాడమీ తథా రాష్ట్రీయ సంస్కృత విశ్వవిద్యాలయः ఇతి ఏతయోః తత్ర సంస్థయోః సంయుక్త తత్వావధానే సమాయోజ్యమానే ధర్మః సంస్కృత సాహిత్యమితి ఏకదివసీయ రాష్ట్రీయ సంస్కృత పరిసంవాదస్య సముద్ఘాటన సమారోహే వయం సర్వేపి సమవేతా ఇతి మోదప్రమోదానందః. ఇదమస్మాకం సుదినం భవతి. కిమర్థం నామ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాః యుయుత్సవః ఇవ ధర్మక్షేత్రే సుధీక్షేత్రే సమవేతాన్ ధర్మమంచ విభూషితాన్ నానాశాస్త్ర నదీష్ణాన్ అభిరాజ రాజేంద్రమిశ్ర కుటుంబశాస్త్రి కృష్ణమూర్తి శ్రీనివాసరావు ప్రభృతీన్ ధర్మపురుషాన్ సజ్జన విలోకనహితం అతహితమేషాంచ భాషితశ్రవణమిత్యుక్తయా రీత్యా తాన్ సర్వాన్ విలోకయంతః వయం సర్వేపి ధన్యధన్యాః ఇతి. యతో ధర్మః తతో జయః ఇతి అస్యాః సంగోష్ఠ్యాః విజయసిద్ధయే ఏవం నిర్విఘ్న పరిసమాప్తయే చ వైదికీం ప్రార్థనాం కర్తుం అవధాని మహోదయాన్ తథా వంశీకుమారం చ సమాహ్వయే. గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిస్సీదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినేవతి ధీనామభిత్రియవతు ఆనో దివో బృహతః పర్వతాదా సరస్వతీ యదితాగంతు యజ్ఞం హవం దేవీజురుషానాఘుతాది జగ్మాన్నో వాతి మృతి తృణోతు. శ్రీగురుభ్యో నమః. హరి ఓం. ధర్మో విశ్వస్య జగతః ప్రతిష్ఠా లోకే ధర్మిష్ఠం ప్రజా ఉపసర్పంతి ధర్మేణ పాపమపనుదతి ధర్మే సర్వం ప్రతిష్ఠితం తస్మాత్ ధర్మం పరమం వదంతి. ఓం ఆనందో బ్రహ్మే దివ్యజానాత్ ఆనందాధ్యేవ ఖల్విమాని భూతాని జాయంతే ఆనందేన జాతాని జీవంతి ఆనందం ప్రయంత్యభిసంవిశంతీతి సైషా భార్గవీ వారుణీ విద్యా పరమే వ్యోమన్ ప్రతిష్ఠితా య ఏవం వేద ప్రతిష్ఠతి అన్నవానన్నాదో భవతి మహాన్ భవతి ప్రజయాపతిభిర్బ్రహ్మవత్యసేన మహాన్ కీర్త్యా సహనావవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. హరి ఓం. అస్మాకం భారతీయ సంస్కృతిమనుసృత్య సర్వాన్ అతిథివర్యాన్ అనురుంధే దీపప్రజ్వాలనార్థం. ఓం దీప్య స్వజాతవేదో భగ్గన్నిర్వృతిం మమ పశోకస్య మహ్యమావహ జీవనం చ దిశో దిశా మానో హింసేజ్జాతవేదో కామశ్వం పురుషం జగత్ అభిప్రతగ్రహాగః శ్రియామా పరిపాతయా జ్యోతిష్పతీన్ వాసాదయామి జ్యోతిర్విదం వాసాదయామి జ్యోతిష్కృతం వాసాదయామి భాస్వతీన్ వాసాదయామి జ్వలంతీన్ వాసాదయామి మల్మలా భవంతీన్ వాసాదయామి దీప్యమానాన్ వాసాదయామి రోచమానాన్ వాసాదయామి యజస్రాన్ వాసాదయామి బృహజ్యోతిషం వాసాదయామి బోధయంతీన్ వాసాదయామి జాగ్రతీన్ వాసాదయామి.
ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्विजवत् वाग्देव्यै नमः। प्रार्थनां समर्पयामि। मंगलादीनि मंगलमध्यानि मंगलान्तानि च प्रतन्ते इत्युक्त्या रीत्या विश्वविद्यालयीय प्रार्थनाया भवति बहुभ्यः वर्षेभ्यः चलन्ती अस्ति। ज्येष्ठैः तावत् कल्पिता सा तां प्रार्थनां करोति कुमारी प्रियं वद। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। यं शैव समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अरहन्नित्यथ जैनशासनरताः कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। ईशानां जगतोऽस्य वेङ्कटपतेः विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीम् विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। श्रीमन् कृपाजलनिधे कृत सर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशील सुलभाश्रितपारिजात श्रीवेङ्कटेश चरणो शरणं प्रपद्ये। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। सर्वेऽपि सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।
ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियञ्च नानृतं भूयात् एष धर्मः सनातनः इत्युक्तया रीत्या तत्र धर्मस्य विषये या संगोष्ठी प्रचलति अस्याः संगोष्ठ्याः कृते एतावत् मनीषिणः अन्तर्वाणयः समागताः सन्ति। तेषां सर्वेषामपि परिचयं दातुम् अहम् आह्वये। अस्याः संगोष्ठ्याः अतिरिक्तसमायोजकान् डॉक्टर भारतभूषणरत्न महोदय सर्वेषां तत्र ओम श्री परमात्मने नमः। ओम नमो वेंकटेशाय। अद्य सुदिनं वर्तते यत् केन्द्र साहित्य अकादमी नवदेहल्ली तथा राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतिः इति अनयोः तत्र उभयोः साम्यम् उभयोः सहमतिक्रमेण अयं कश्चन कार्यक्रमः धर्मः संस्कृतसाहित्यम् इति तत्र कार्यक्रमस्य आयोजनम् अस्माभिः क्रियते। एतदर्थम् अस्माकम् आह्वानम् अङ्गीकृत्य समागताः सन्ति भारतस्य विभिन्नेभ्यः प्रदेशेभ्यः अनेके अतिथयः। केचन अतिथयः मार्गे सन्ति समागच्छन्तः सन्ति। तत्र विशेषतया अस्मिन् कार्यक्रमे ये प्रमुखाः वर्तन्ते वयोज्येष्ठाः वर्तन्ते आचार्याः अभिराजराजेन्द्रमिश्रमहोदयाः तेषां परिचयः किं वा अस्माभिः दातुं शक्यते। भवन्तः सर्वे अपि जानन्ति संस्कृतसाहित्यजगति यदि महान्तः केऽपि विद्वांसः सम्प्रति वर्तन्ते ते भवन्ति अभिराजराजेन्द्रमिश्रमहोदयाः। विशेषतया भिन्नभिन्नविश्वविद्यालयेषु ते कुलपतिरूपेण आसन्। केन्द्रसाहित्य अकादम्याः संस्कृतभाषायाः इमे भवन्ति प्रमुखाः सम्प्रति एवमेव ते संस्कृतप्राणाः भवन्ति अभिराजराजेन्द्रमिश्रमहोदयाः। अतः तेषां सर्वादौ अस्माभिः पुष्पगुच्छप्रदानेन स्वागतं क्रियते। अहं कुलपतिमहोदयान् सम्प्रार्थये भवन्तः कृपया अभिराजराजेन्द्रमिश्रमहोदयान् सभाजयन्तु स्वागतं कुर्वन्तु इति। धन्यवादः आचार्याः। एवं अस्माभिः सह वर्तन्ते आचार्याः वेम्पटी कुटुम्बशास्त्रीमहोदयाः। वयं सर्वेपि जानीमः राष्ट्रीयसंस्कृतसंस्थानस्य इदमिदानीं केन्द्रीयसंस्कृतविश्वविद्यालयरूपेण परिणमितं वर्तते। तस्य संस्थानस्य इमे भवन्ति तत्र इतिहासपुरुषाः। यतः एतेषां कौलपत्ये एव राष्ट्रीयसंस्कृतसंस्थानस्य अत्यन्तम् अद्भुतपूर्वविकासः सञ्जातः। तथा भवन्ति इमे आचार्याः कुटुम्बशास्त्रीमहोदयाः। विविधशास्त्रेषु पारङ्गताः, न तु केवलं वेदान्तशास्त्रे अपि च साहित्यशास्त्रे अपि तेषां गतिः महती वर्तते। अतः तेषाम् आचार्याणां वेम्पटी कुटुम्बशास्त्रीमहोदयानां स्वागतं कर्तुम् अहं मान्यमान्यान् कुलपतिमहोदयान् सम्प्रार्थये। अस्माकं पार्श्वे वर्तन्ते आचार्याः के श्रीनिवासराव महोदयाः। ये तावत् अस्य कार्यक्रमस्य आधारपुरुषाः इति वक्तुं शक्नुमः। यद्यपि ते संस्कृतज्ञाः न सन्ति, केन्द्रसाहित्य अकादम्याः ते भवन्ति सचिवाः, कैबिनेट रैंक ऑफिसर भवन्ति, तथापि संस्कृतप्राणाः वर्तन्ते के श्रीनिवासराव महोदयाः। यदा यदा संस्कृतस्य कार्यक्रमस्य कृते अस्माभिः आह्वानम् अथवा प्रपोजल दीयते सद्यः ते अङ्गीकुर्वन्ति। विशेषतया अस्माकं तिरुपति विश्वविद्यालये यदि कोऽपि कार्यक्रमः भवतु इति प्रस्तावः गच्छति तेषाम् अङ्गीकारः अवश्यमेव भवति। प्रतिवर्षम् एकैकः कार्यक्रमः अत्र भवति तेषामेव कारणात्। अन्यत्र कुत्रापि एवं स्थितिः नास्ति। अन्यत्र सर्वत्र तत्र अप्लै कुर्वन्ति, परन्तु तथा ते तत्र मानपरीक्षणं कुर्वन्ति केन्द्रसाहित्यजनैः, परन्तु अस्माकं विश्वविद्यालयस्य कृते तेषां प्रीतिः वर्तते। अस्माकं कार्यक्रमस्य सञ्चालने ते अत्यन्तं प्रीताः सन्ति इति हेतोः अस्माकं कार्यक्रमेषु ते कदापि नाङ्गीकुर्वन्ति, सर्वदा आगच्छन्ति अपि। अत्यन्तं तत्र ते विशेषतया तेषां विषये
विषये किं वा वक्तव्यं केन्द्रसाहित्य अकादमी मध्ये यदा ते सचिवरूपेण प्रविष्टाः तदानीं पूर्वं तु एकैव पुरस्कारः आसीत् साहित्य अकादमी पुरस्कारः परन्तु इदानीं 5 पुरस्काराः युवपुरस्कारः बालसाहित्यपुरस्कारः अनुवादपुरस्कारः सर्वेपि पुरस्काराः एतेषां समये एव विशेषतया अहं चिन्तयामि एतेषां काले अतः संस्कृतस्य कृते छात्राः अपि इदानीं कश्चन पीजी छात्रः यदि सम्यक्तया लिखति सोऽपि युवपुरस्कारं प्राप्तुं प्रभवति तेषां कारणात् एवमेव तत्र पुस्तकानां प्रकाशनं भवतु सर्वेषु विषयेषु अपि तेषां रुचिः वर्तते विशेषतया संस्कृतस्य कृते तेषां रुचिः अस्ति अतः अहम् अस्माकं मान्यमान्यान् कुलपतिमहोदयान् सम्प्रार्थये तान् भवन्तः सभाजयन्तु स्वागतं कुर्वन्तु च अस्माभिः सह वर्तन्ते अस्माकं मान्याः कुलपतयः ते भवन्ति एतस्य कार्यक्रमस्य प्रारूपं ते एव कृतवन्तः कथं भवेत् किं भवेत् के विद्वांसः अत्र आगच्छन्ति एतस्मिन् सर्वस्मिन् अपि विषये तेषामेव तत्र उपदेशः आसीत् अपि च ते यथा प्रशासने यथा तेषां पाण्डित्यं तथैव शास्त्रे अपि पाण्डित्यम् आचार्याः GSR कृष्णमूर्ति महोदयाः I request the Secretary Sahitya Academy because it's a collaboration so kindly welcome our Vice Chancellor Professor GSR Krishnamurthy sir. Thank you, sir. एवमेव एन सुरेश बाबू महोदयाः ये तावत् कुलपतीनां दक्षिणपार्श्वे वर्तन्ते ते तु कार्यक्रमस्य सर्वं सञ्चालनं कुर्वन्ति देहल्याम् उपविश्य तिरुपतौ किं किं भवति साहित्य अकादमी विषये सर्वं तत्र सर्वोऽपि संवादः तेषां पार्श्वे भवति एन सुरेश बाबू महोदयाः यद्यपि ते संस्कृतज्ञाः न सन्ति परन्तु संस्कृतेन एव सम्भाषणं कुर्वन्ति भवन्तः यदा शृण्वन्ति तेषां भाषणम् आश्चर्यचकिताः भविष्यन्ति अतः तेषां कृते स्वागतं कर्तुम् अहं मान्यान् कुलपतिमहोदयान् सम्प्रार्थये धन्यवादः आचार्यः एवं अनेके विद्वांसः अत्र समागताः सन्ति विशेषतया वाराणसीतः आचार्यः विन्ध्येश्वर प्रसाद मिश्र महोदयाः समागताः सन्ति दुर्बल प्रभाकर शर्मा महोदयाः समागताः सन्ति अनेके विद्वांसः सम्प्रति समागच्छन्तः सन्ति अतः तेषां सर्वेषामपि अतिथीनां परिचयपूर्वकं मधुज्योति महाभागाः अपि समागताः सन्ति अतः एतेषां कृते सर्वेषां कृते अतिथीनां कृते अहं तावत् परिचयप्रदानपूर्वकं मदीयं वाक्यम् अत्रैव उपसंहरामि धन्यवादाः सर्वेपि छात्राः सर्वेपि विशेषतया विश्वविद्यालयस्य अनेक अध्यापकाः अत्र समागताः सन्ति तेषां सर्वेषां विषये आचार्याः रङ्गनाथन महोदयाः सूचयिष्यन्ति धन्यवादाः धन्यवादः भरतभूषणाय एतावत्पर्यन्तम् अतिथीनां परिचयः प्रदत्तः तत्र अहं चिन्तयामि अस्माकं श्रीनिवासराव महोदयाः ते तु संस्कृतज्ञाः न सन्ति इति एका वार्ता किन्तु ते संस्कृतज्ञाः एव तत्र नास्ति संशयः यतोहि अहं जानामि ते तु न केवलं संस्कृतज्ञाः अपि तु संस्कृतप्रेमिणः भवन्ति अहं जयपुरं गतवान् साहित्य अकादमी पक्षतः ते तादृशरूपेण संस्कृतज्ञानां विषये एवं संस्कृतभाषायाः विषये श्रद्धां ददति अतः अवश्यं ते संस्कृतज्ञाः एव एतेपि संस्कृतज्ञाः एव अस्माकं सुरेश बाबू महोदयाः यतोहि तेषां तादृशी प्रीतिः विद्यते एवं संस्कृतमपि अधीतवन्तः तादृशाः महानुभावाः अत्र समागताः सन्ति यदुक्तं भरतभूषणेन यत्र कुत्रापि संस्कृत ते तु केवलं केन्द्रसाहित्य अकादमी पक्षतः ते सचिवाः इति नाम केवलम् एकस्याः भाषायाः न प्रायः 24 भाषाणां ते तावत् सचिवाः भवन्ति श्रीनिवासराव महोदयाः तर्हि पश्यन्तु तासु भाषासु
या तावत् मातृभाषा भवति सर्वासां भाषाणां देवभाषा भवति तस्याः भाषायाः कृते श्रीनिवासराव महोदयः तथा तत्र आदरं ददति इत्यत्र अस्माकं सर्वेषामपि तत्र आनन्दः जायते। तादृशाः अस्माकं तत्र केन्द्रसाहित्य अकाडेमी तत्र या संस्था भवति तस्याः नाम सचिवमुख्याः नाम अत्यन्तम् अयं विषयः तावत् आनन्दस्य विषयः भवति। ते तु मितभाषिणः भवन्ति, अहं सर्वदा जानामि। तेषां दर्शनेन कोऽपि अरे अयं बहु न भाषते एवमेव तूष्णीं तिष्ठति किल, ये तावत् बहु कार्यं कुर्वन्ति ते बहु न भाषन्ति, ते बहु कार्यसम्पादनकुशलाः भवन्ति। अहं सर्वदापि चिन्तयामि तां दृष्ट्वा बहु न हसन्ति, बहु न वदन्ति, केवलं तथैव, किन्तु संज्ञया एव सर्वं कार्यं साधयितुं शक्नुवन्ति ते श्रीनिवासराव महोदयाः। एवम् अधुना तावत् तान् अनुरुन्धे अत्र नाम स्वागतसम्बोधनं कर्तुम् अहं श्रीनिवासराव महोदयान् अनुरुन्धे अधुना। Namaskar. Good morning to all of you. Respected Professor Abhiraj Rajendra Mishra ji, eminent Sanskrit scholar and writer. Respected Professor V. Kutumba Shastri Garu, distinguished Sanskrit scholar, writer and critic. Professor G.S.R. Krishnamurthy Garu, Vice Chancellor, National Sanskrit University, and also eminent Sanskrit poet and scholar. Professor C. Ranganathan Garu, Dr. Bharat Bhushan Radji, my colleague N. Suresh Babu, Professor Vindeshwar Prasad Mishra ji, respected D. Prabhakar Sharma Garu, and all the participants of this program, distinguished faculty of this prestigious university, and also the students. Professor K. Madhujyoti Garu, eminent Telugu writer and scholar, and also head of the department in Padmavati Mahilaka University, and honorable friends of Sahitya Academy. I am glad to welcome all of you for this dialogue symposium on righteousness in Sanskrit literature. At the outset, I would like to state that you are all experts in Sanskrit literature, and hence, while welcoming all of you, will just share some of my thoughts on the topic of this symposium with all of you. Friends, every community and civilization on earth have always had some concept of what is right and wrong, what is justice, and they also had a lord or god or goddess of justice. Sometimes, and in some ancient civilizations, the concept of justice, righteousness, and the lord overseeing them took a negative connotation like revenge, wreaking, getting equated with the idea of justice. So, we come across Tupo in the case of Chinese, Adrasya of the Greeks, and so on. In fact, some of them were created out of inanimate matter, like in the case of automation golem. In Hindu and Indian civilization, the idea of righteousness or dharma is completely positive in nature and scope. Hindus even had the understanding of the changing nature of dharma with time and place. But it pains me to add here, in the modern and contemporary times, the idea of dharma and the Lord of Justice Yamadharmaraja stand vitiated, and mercifully the idea of dharma and the Lord have not turned into the philosophy and directive principles of some neighboring religions. Be that as it may, dharma is the eternal and inherent nature of reality, something that holds or bears a cosmic law that underlies
order of human behavior and social order, something that is at the foundation of twin complementary principle of Rita and Satya. It may look like there are multitude of means and interpretations of dharma, but they all denote the same thing despite many words. Stemming from dharman, it is something that is established or firm, meaning to say sustainer or supporter. In the past, there have been attempts in the Western world to try and translate dharma in their language after seeing dharma as the underlying foundation of Indian culture, whether explicitly pronounced or not. Some Hindus and Indians might have embraced some other religions, but they all have the same dharmic core. This clearly proves that dharma is not a religious concept, but the eternal law which the Hindus discovered very early. In fact, dharma is applicable to all life forms, not merely human life and human societies and all civilizations on earth. In fact, dharma is not merely applicable to life and societies on earth, but also on the gods and goddesses. Just like the concept of beginning and end, the idea of pralaya, dharma is also applicable to the world of gods. As the dharma in Sanskrit literature, one can find most of Sanskrit literature contains this, even in the non-religious legal digests, kavya literature, etc. Even the regional Sanskrit literature contains plenty of material on dharma, and it is such material showcases diversity within Sanskrit literature. That is the topic for another day and another platform. As per the source of dharma in Sanskrit literature, one gets understanding and espousal of doctrine of dharma in the Vedas, and that is the earliest. The Upanishads reveal the marvelous range of understanding of dharma and varied applications. So we have even dharma literature in Sanskrit with respect to sannyasa. If I am not wrong, it is Sanskrit and Hinduism that contain dharma literature for renunciants, and I don't think others have codes for renunciants in the depth and range that Sanskrit literature has. It is often assumed Puranas and Upapuranas do not have any material related to dharma, but all of them has more than sufficient codes, rites of passages, rules, and the ideals of purusharthas in abundance. The epics of India, the Ramayana and the Mahabharata, are definitely the sources of dharma, and the Mahabharata especially reflects the changing nature of dharma from one place to another and over time. The author of the Mahabharata, Sri Vedavyasa, appeals towards the end of Srimad Bhagavat Mahapurana that people should not leave the path of dharma and need not be fixated to dharma in books, but at least should strive to follow dharma that is prevalent in that time and their place. Smriti literature in Sanskrit sets the gold standard for dharma. We have Dharma Sutras, Apastamba, Vasishta, etc., Graha Sutras, etc., and together they cover the entire country and civilization. Even today, we can find traces of various Smritis in the current day law, such as Manusmriti, Yajnavalkya Smriti, etc. What dharma doctrine in Sanskrit literature, that is dharma philosophy, can be found in almost in all the literature of major languages of India, highlights is that true to the nature of dharma as universal, no section of the society should be left out of the ambit of dharma, and that is why we have dharma literature for sannyasins and others. Later texts like Eti Dharma Prakasha by Vasudeva Asrama, Eti Dharma Samuchaya by Yadav Prakasha, and Sannyasa Vidhi by Vishnu Tirtha
showcase the Dharma literature for sannyasins beyond the Sannyasa Upanishads. Dharma doctrine, as expressed in Sanskrit literature, is not an enunciation of some dry philosophy of ideals rooted in utopia, but rather reflection and portrayal of practical and personal philosophy. In fact, darshanas themselves are practical and personal, and not some philo plus sophia is equal to love of wisdom. In fact, all the Hindu philosophical principles found in Sanskrit literature are personal and practical. There is nothing that is not useful to people with respect to dharma as expounded in Sanskrit literature, and all that is found in the sources of dharma are part of purusharthas that lead people to highest of goals and uplift them from the mundane carnal pit searching ideas. With these few words, I am glad to welcome all of you once again. Thank you all. श्रीनिवासराव महोदयानां कृते धन्यवादाः। श्रुतिस्मृति इतिहास पुराणादिषु धर्मस्य तावत् कीदृशं माहात्म्यमस्ति इत्यादिकम् अत्यन्तं सरलया रीत्या ते अधुना उक्तवन्तः। तेषां कृते धन्यवादान् व्याहरामि। अनन्तरम् अस्माकम् इतः पूर्वमेव भरतभूषणमहोदयेन उक्तं, को वा आचार्यान् विश्वविख्यातान् कवितल्लजान् अभिराजराजेन्द्रमिश्रान् न जानाति। सर्वोऽपि संस्कृतलोकः तान् नमति प्रणमति च। ते ज्ञानवृद्धाः, वयम् अन्यत्र वदामः अयं ज्ञानवृद्धाः वयोवृद्धाः इति, किन्तु एतद्वयमपि एतेषां विषये अवश्यम् अन्वेत्येव। तादृशाः महानुभावाः अहं सर्वदापि चिन्तयामि। अस्माकं तु यत्र कुत्रापि गमने काचन तावत् अर्थात् नीरसता भवति, अरे तावत् दूरं गन्तव्यं। यत्र कुत्रापि संस्कृतस्य सङ्गोष्ठ्यः भवन्तु, एते अग्रेसराः भवन्ति आचार्याः, तेषाम् अहं चिन्तयामि अर्थात् प्रभुशक्ति, मंत्रशक्ति, उत्साहशक्ति, शक्तित्रयसम्पन्नाः भवन्ति अभिराजराजनमिश्रमहोदयाः। अनेन कारणेन त्रिवेणीकवि एतेषां सत्यं त्रिवेणीकवयः तादृशाः महान्तः अस्माकं विश्वविद्यालयं प्रति आगताः इति कृत्वा वयं सर्वेपि वस्तुतः धन्यधन्याः एव। तान् आचार्यवर्यान् सम्प्रार्थये अत्र परिचयात्मकं भाषणं विधातु। अस्याः सभायाः अध्यक्ष आप है ना? अस्याः सभायाः ये केपि अध्यक्षवर्याः वर्तन्ते अस्माकं सम्मानभाजः बहुमानभाजः, यतो हि सर्वेपि अत्र बन्धुरत्नभूताः पुण्यभूताः वर्तन्ते। सौभाग्यवशात् ते सर्वेपि महान्तः विपश्चित्तल्लजाः, अथ च संस्कृत जगति अभिख्यां समुपगताः, प्राच्यविद्यायाः अनेकासु शाखासु लब्धप्रतिष्ठाः संस्कृतस्य संरक्षकाः वर्तन्ते। तान् सर्वान् अहं वाणीर्वृत्त्या प्रणमामि। मत्समक्षमपि तावत् मध्यशालम् अनेके सुपरिचिताः मम सहाध्यायिनः समवयस्काः सुहृदवर्याः विद्यार्थिनः कनिष्ठमित्रभूताः सर्वेपि तावत् अत्र वर्तन्ते। नामग्राहं सर्वेषां स्मरणं कर्तुं न प्रभवामि, तथापि
सर्वेभ्यः यथोचितम् आशीर्वादवितरणं कृत्वा किञ्चित् कथयितुम् इच्छामि। बन्धवः, अस्मिन् तपोनुष्ठानवहिते देववाण्याः केन्द्रे चिरकालानन्तरं समागतोऽस्मि। यदा यदा अहम् अत्र आगच्छामि विचित्रैव तावत् अनुभूतिः जायते। अत्र विद्यमाना या संस्कृतवैदग्धी, या पाण्डिती, या साहिती वर्तते, अथ च अस्य केन्द्रस्य उपरि भगवतां बालाजी तिरुपति महाशयानां यादृशी कृपा वर्तते, तां कृपां स्मारं स्मारम् अस्माकमपि महती प्रीतिः सञ्जायते। अत्र आगत्य आत्मानं तावत् पवित्रं मन्ये इत्येव कथयित्वा तावत् अग्रे सरामि। मत्समक्षं वर्तन्ते अस्माकं कविमित्रवर्याः दौर्बल प्रभाकर महाशयाः। एतेषां कविता अस्माकं पीठिकायाः तावत् मुख्या कविता वर्तते, मुख्यस्वरः वर्तते इत्यहं मन्ये। बन्धवः, अद्य तावत् इयं विषयम् अधिकृत्य इयं सगोष्ठी प्रवर्तते। अस्याः विषये मदीयं किञ्चित् विस्तृतं वाचिकं न वर्तते, यतोहि अस्माकं मध्ये वर्तन्ते अस्माकं पीठिकायाः अत्यन्तमेव भास्वर नक्षत्रभूताः पंडितवर्याः डॉक्टर कुटुम्बशास्त्रिणः, यान् प्रति अहं तावत् अतीव सश्रद्धोऽस्मि प्रारम्भकालतः एव। प्रभूतः समयः अस्माभिः सहैव तावत् गमनेन आगमनेन व्यतीतः। तेषां पाण्डित्य विषये किं कथयिष्यामि। बहुषु अवसरेषु ते तावत् मया प्रत्यक्षम् अक्षिलक्षीकृताः वर्तन्ते। एतादृशी कापि व्यवस्था न वर्तते संस्कृत साहित्यस्य, एतादृशं किमपि शास्त्रं न वर्तते, एतादृशं किमपि अध्ययन क्षेत्रं न वर्तते यत्र भवतां तावत् सुखप्रवेशः न स्यात्। यथा ते प्राक्तनकाले आसन् तथैव तावत् इदानीमपि निरन्तरमेव स्वाध्यायशीलाः, निरन्तरमेव विदुषां कृते अथ च विद्यार्थिनामपि कृते तथैव स्रोतोभूताः इदानीमपि वर्तन्ते। एतादृशाः विद्वांसः एव अस्माकं युगस्य महर्षयः सन्ति। अस्माकं युगस्य ते एव महर्षयः ब्रह्मर्षयः सन्ति। तैः एव इयं संस्कृतवाणी जीवति, अग्रे चापि तावत् जीविष्यति तरां। बन्धवः, धर्मस्य विषयः अतीव गूढः विषयः वर्तते। अत्र तावत् केवलं परिचाययितुम् अहम् अत्र आगतोऽस्मि, परन्तु तस्य सुदृढं व्याख्यानं, तस्य युक्तियुक्तं व्याख्यानम् अस्माकं मित्रवर्याः एव करिष्यन्ति, त एव अत्र क्षमाः वर्तन्ते। परन्तु अहं तावत् वाचोयुक्त्या किञ्चित् कथयितुम् इच्छामि यत् एतादृशं युगं समागतं वर्तते। ये अधर्मज्ञाः सन्ति त एव तावत् धर्मं व्याख्यातुं बद्धपरिकराः सन्ति। त एव निरन्तरमेव तावत् टीवी मध्ये सीरियल मध्ये वयं पश्यामः कीदृशाः विद्वांसः समायान्ति धर्मस्य व्याख्यां कर्तुम्। आज तक इति धारावाहिकेन ये आमन्त्रिताः वर्तन्ते ते तावत् दारुकौशिकाः एव सन्ति। धर्मस्य क ख गकारमपि न जानन्ति, परन्तु त एव हिन्दू धर्मं व्याख्यान्ति। ते तावत् राजनेतारः स्युः, ते तावत् प्रसिद्धाः स्युः। इदानीं ये राजधान्यां निवसन्ति त एव तावत् पंडिताः, त एव विपश्चितः। ये सुखेन समुपलब्धाः त एव महान्तः विद्वांसः। ये प्रधानमन्त्रिणाम् अन्येषां मन्त्रिणां वा परिचिताः त एव तावत् विपश्चित तल्लजाः। परन्तु ये तावत् क्वचित् कोणे तपस्यां कुर्वन्ति, क्वचित् विवरे निलीनाः वर्तन्ते, क्वचित् तावत् धर्मग्रन्थेषु विलीनाः वर्तन्ते, तेषां नामापि इदानीं कोऽपि न जानाति। एतादृशं तावत् युगं समायातं वर्तते।
अथ च धर्मः तावत् चतुष्पथे न वर्तते, धर्मस्य तत्त्वं निहितं गुहायां। प्राचीन कालेपि लक्ष वर्षेभ्यः प्रागपि धर्मस्य तत्त्वं क्वचित् गुहायाम् एव निहितम् आसीत्। इदानीमपि धर्मः क्वचित् गुहायाम् एव वर्तते, गुहायाम् एव वर्तते। वयं तावत् गुहावासिनः न तावत् सामान्यैः जनैः अवलोक्यामहे। अस्मादेव कारणात् अस्माकं कापि प्रतिष्ठा न वर्तते, अस्माकं कृते क्वचिदपि निमन्त्रणं न वर्तते, कोऽपि अस्मान् श्रोतुं बद्धपरिकरो न वर्तते। त एव श्रूयन्ते ये तावत् अल्पज्ञाः अथवा अज्ञाः अथवा मूढाः वर्तन्ते। ते तावत् कश्चित् कथयति यत् हिंदू धर्म अन्यः हिंदू अन्यः। कोऽर्थः? अस्माभिः तावत् अभिधा पठिता, लक्षणा पठिता, व्यञ्जना पठिता, परन्तु कया शक्त्या अस्य वाक्यस्य अर्थः ज्ञेयः इति वयमेव तावत् न जानीमः। एतादृशाः तावत् सामान्यतः आयान्ति। तर्हि धर्मस्य विषये यादृशी चर्चा आसीत् कदाचित् कठोपनिषदि, यम धर्मं व्याख्यातुं भगवान् यमोपि आत्मानम् असमर्थं प्राप्नोति, तम एव धर्मम् अत्र व्याख्यातुं वयं सन्नद्धाः इदानीं। तर्हि अतीव सावधानतया इदं तत्त्वम् अस्माभिः व्याख्येयं वर्तते इत्येव तावत् अहं कथयितुम् इच्छामि। प्रथमः बिन्दुः यः मम मनसि वर्तते यत् कोऽयं धर्मः। यथा मया पठितं, न जाने भवतां का अनुभूतिः वर्तते, परन्तु मम तावत् सामान्यतः इयमेव अनुभूतिः वर्तते यत् धर्मः ईश्वरस्यैव पर्यायभूतः। धर्मः ईश्वरस्यैव पर्यायभूतः। यह कश्चित् धर्मः, यह कश्चित् ईश्वरः, यह कश्चित् परमेश्वरः, यह कश्चित् अन्येषु धर्मेषु अन्यैः नामभिः संबोध्यते, स परमेश्वरः एव धर्मः, धर्मस्वरूपः एव परमेश्वरः। अतएव यदा अस्माकम् ईश्वरः कथयति एकोऽहं बहुश्याम, तदा अहम अवगच्छामि यत् ईश्वरः आत्मानं विभज्य बहुरूपताम् उपेतुं प्रयतते। तदेव तावत् गीतायाम् उक्तं यत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। यत् ऋग्वेदे आसीत् यत् वाक्यं, यत् उपनिषदि क्वचित् कस्मिन्नपि काले आसीत्, सृष्टि प्रणयन वेलायां स एकाकी न रमते सोचिन्तयत् एकोऽहं बहुश्याम, इदमेव तावत् आसीत् सृष्टेः कारणं। सृष्टेः न किमपि अन्यत् कारणं। यथा बालकस्य, यथा शिशोः नर्तनस्य क्रीडनस्य किंचित् कारणं न भवति, तस्य तरङ्गः एव तावत् कारणम्। आत्मानं सुखयितुं यः कोऽपि उल्बणः भावः समायाति तदेव स एव तावत् कारणं वर्तते शिशोः क्रीडायाः। तेनैव प्रकारेण शिशुरूपस्य तस्य परमेश्वरस्यापि सृष्टिकरणे किमपि अन्यत् गभीरं कारणं न वर्तते। कारणम् एतदेव यत् सः एकाकी आसीत्, एकाकी न रमते स्म। अतएव आत्मानं रमयितुम् आत्मानम् एव तावत् प्रथमं द्विधा, पश्चाच्च त्रेधा चतुर्धा षड्धा लक्षधा तावत् विभाजयान् चकार। एतदेव सृष्टेः कारणम् आसीत्। अनेनैव प्रकारेण सृष्टिः आसीत्। परन्तु यतो हि एकः एव ईश्वरः धर्मस्वरूपः, लक्षरूपः, कोटिरूपः, अर्बुदरूपः सञ्जातः, अतएव अर्बुदमितेषु जनेषु प्रत्येकं हृदये असौ ईश्वरः विद्यमानोऽस्ति। तदेव तावत् वचनं
वेदेषु समुपलभ्यते, अथर्ववेदे विशेष रूपेण सविस्तरं निरूप्यते, परंतु तदेव वाक्यं तावत् द्वापर कालीने महाभारतेपि श्रीमद्भगवद्गीतायां स्पष्ट रूपेण नन्दनन्दनेन भगवता श्रीकृष्णेन कथितं यत् ईश्वरः सर्वभूतानां हृद्देशे तिष्ठति। एतादृशः वर्तते अस्माकम् ईश्वरः। हिन्दूनाम् ईश्वरः इति वक्तव्यं। किं कथयामि, यद्यपि अयं शब्दः अस्माभिः आत्मनः कृते न प्रयुक्तः, परन्तु अन्ये जनाः यदि अस्मान् हिन्दू रूपेण हिन्दू नाम्ना जानन्ति, प्रत्यभिजानन्ति, तर्हि अत्र अस्माकं न कोऽपि दोषः। वयं तु तावत् भारतीयाः, वयं वैदिकाः, वयं भारतीयाः, भारतीय प्रजाः, परन्तु वयमेव तावत् इदानीम् अन्येषां तुलनायां हिन्दवः। यतो हि वयम् अमुस्लिमाः, वयम् अख्रिस्ताः, अतएव वयं हिन्दवः। तर्हि हिन्दूनां यः कोऽपि ईश्वरः वर्तते, यद्यपि अस्माकम् ईश्वरः कोऽपि पृथक् ईश्वरः न वर्तते, यतो हि वयं समग्रमेव विश्वं भारतं मन्यामहे, समग्रमेव वैश्विकं धर्मं सनातन धर्मं मन्यामहे, समग्राम एव विश्वभाषां संस्कृत भाषां मन्यामहे। अस्माकं न तावत् खण्डदृष्टिः, अस्माकं तावत् साङ्गोपाङ्गा दृष्टिः वर्तते। संस्कृतौ अपि, धर्मे अपि, विचारे अपि, सर्वत्रापि केवलम् अस्माकम् एव पूर्वपुरुषः महर्षिः कोऽपि आसीत् येन तावत् एतादृशी घोषणा कृता, सा प्रथमा संस्कृतिः विश्ववारा। इयं संस्कृतिः अस्माकं वर्तते, या खलु प्रथमा संस्कृतिः। अर्थात् मत्तः प्राक् कापि संस्कृतिः नासीत्। इयं संस्कृतिः अस्माभिः निर्मीयते, परन्तु कीदृशी इयं संस्कृतिः? इयं संस्कृतिः प्रथमा वर्तते इति प्रथमं वैशिष्ट्यं। द्वितीयं वैशिष्ट्यं वर्तते यत् इयम् अस्माकीना संस्कृतिः विश्ववारा संस्कृतिः वर्तते। विश्ववारा अर्थात विश्वं संसारं वारयते रक्षति इति विश्ववारा। केवलं भारतीय संस्कृतिः एव समग्रं विश्वं रक्षितुं समर्था आसीत्, समर्था अस्ति, समर्था भविष्यति। अन्या कापि संस्कृतिः विश्वस्य का कथा स्वकीयं राष्ट्रमपि रक्षितुं न समर्था। राष्ट्रस्य का कथा स्वकीयं कुलमपि, स्वकीयं जनपदमपि रक्षितुं न समर्था वर्तते। सर्वेषां दुर्दशां भवन्तः पश्यन्त्येव। आत्मनि एव तावत् खञ्जीभूताः, आत्मन्येव तावत् मूकीभूताः, आत्मन्येव तावत् अङ्गभङ्गीभूताः वर्तन्ते सर्वेपि। कुत्रापि सुखं न वर्तते। यदि सुखं क्वचित् अवशिष्टं वर्तते तर्हि इदानीमपि केवलं भारतवर्षे एव सुखं वर्तते। यतो हि अस्माकं राष्ट्रे संस्कारविहीनः सामान्य जनोपि तावत् धर्मज्ञः। सामान्य धर्मं, यं धर्मं कश्चित् विश्वविद्यालये प्राध्यापकः जानाति, तमेव धर्मं मूर्खोऽपि जानाति, तमेव धर्मं संस्कार विहीनोऽपि जानाति। चौरोऽपि तावत् चौर कर्मात् प्राक् भगवन्तं शिवं स्मरति। हे प्रभो, अद्य तावत् लाभः स्यात्। ये तावत् दुष्कर्मरताः सन्ति तेऽपि तावत् स्वकीयम् इष्टदेवं स्मृत्वैव तावत् स्वकीयं कार्यं प्रवर्तयन्ति। एतादृशः धर्मः अस्माकं वर्तते। तर्हि बन्धवः, एतादृशः सर्वव्यापी धर्मः केवलं भारतवर्षे एव समुद्भूतः समुज्जातः। तस्यैव धर्मस्य वयं रक्षकाः। तस्मिन् धर्मस्य यथा मानवस्य जीवने विविधानि परिवर्तनानि जायन्ते, प्राक् शिशवः, पश्चात् पौगण्डाः, पश्चात् युवानः, पश्चात् प्रौढाः, इदानीं तावत् वृद्धाः सञ्जाताः। तेनैव प्रकारेण धर्मेऽपि तावत् विवर्ताः समायान्ति। यद्यपि धर्मः अनाद्यन्तः वर्तते, सनातनः वर्तते, तथापि
काले काले तत्रापि तावत् परिवर्तनानि संजायन्ते तथापि हिंदू धर्म सनातन एव वर्तते यतो हि हिंदू धर्मस्य खंड दृष्टि न वर्तते। हिंदू धर्म सकल विश्वम अभिलक्ष्य तावत् चिन्तयति इदमेव तावत् अस्माकं वैशिष्ट्यम् इदमेव वैशिष्ट्यम् अन्ये मूढाः न जानन्ति तस्मादेव कारणात् अस्मभ्यं द्रुह्यन्ति अस्मात् एव कारणात्। परन्तु चिन्तयन्तु तावत् यदि धर्मः सनातनः वर्तते तर्हि सनातनस्य अर्थः भवति आद्यन्तविरहितः। परन्तु यस्य धर्मस्य प्रारंभः संजायते हजरत मूसा महोदयेन सार्धं यस्य धर्मस्य प्रारंभः संजायते ईसा महोदयेन सार्धं यस्य धर्मस्य प्रारंभः संजायते हजरत मोहम्मद रसूल महोदयेन सार्धं सः धर्मः केन कस्मात् कथं केन प्रकारेण असौ धर्मः सनातनः कथ्येत अयं प्रश्नः समायाति। परन्तु एतादृशाः प्रश्नाः अतीव जटिलाः वर्तन्ते प्रायेण विवादस्य विषयकाः वर्तन्ते यतो हि सत्यं स्वीकर्तुम् असीम धैर्यस्य आवश्यकता भवति संयमस्य आवश्यकता भवति। वयमपि एमे परीक्षोत्तीर्णाः तेऽपि तावत् एमे परोक्षोत्तीर्णाः भवन्तः अस्मान् विषये निन्दावचनं कुर्वन् कथयन्तु अस्माकं देवान् तावत् दुर्वचोभिः सम्बोधयन्तु परन्तु अस्माकं धैर्यम् अस्माकं संयमः न तावत् अपक्षयति यतो हि वयं जानीमः यत् अयम् अस्य दोषः। परन्तु तदेव यदि अस्माभिः कथ्येत तर्हि शिरच्छेदः स्यात् तर्हि तत्केव तत्क्षणम् एव अस्माकं मरणं स्यात्। अतएव एतादृशाः प्रश्नाः न तावत् जनसंसदि प्रकाशम् उत्थापनीयाः सन्ति। धर्मस्य तत्त्वम् अतीव जटिलं वर्तते। भवन्तः पश्यन्त्येव यत्र कीदृशा असहिष्णुः सञ्जाताः जनाः आत्मविरुद्धं न किञ्चिदपि श्रोतुं ते समीहन्ते। परन्तु अस्माकं धर्मे तु भगवान् वेदव्यासः एव कथयति आत्मनः प्रतिकूलानि परेषां न समाचरेत्। स एव धर्मः आत्मनः प्रतिकूलानि परेषां न समाचरेत्। तेन पुनः कथितम् अन्येन वा कथितं यत् 18 पुराणेषु व्यासस्य वचनद्वयम् परोपकारः पुण्याय पापाय परिपीडनम्। किम् इदं वाक्यं केवल हिंदू ही एव जानाति न अन्ये अस्माकं भ्रातरः जानन्ति। ये इदानीम् आतंकवादिनः सञ्जाताः ये इदानीं लव जिहादवादिनः सञ्जाताः किं ते न जानन्ति यत् पापाय परिपीडनं भवति परोपकारः पुण्याय भवति। अत्र का आवश्यकता वर्तते वेदव्यासस्य। इदं वाक्यं तु सर्वेषां हितकरं वाक्यं वर्तते परन्तु अन्यैः तावत् इदं वाक्यं न स्वीक्रियते। तर्हि एतादृशी कापि व्यवस्था अस्माकं वर्तते। अस्माभिः सधैर्यं सर्वम् अवलोकनीयं। शनैः शनैः समयः अस्माकम् अनुकूलताम् उपयाति। वयं तावत् विश्वस्मः यत् आगामिनि काले कदाचित् पुनः रामराज्यं समायास्ति। आगामिनि काले पुनरपि तावत् द्वापरयुगीनः भगवतः श्रीकृष्णस्य साम्राज्यं समायास्यति। यदा भारतं भविष्यति तर्हि एतादृशः धर्मः अत्र तावत् व्याख्यास्यते। एतदर्थं वयं सर्वेपि पुञ्जीभूताः एतादृशम् एव धर्मं संस्थापयितुं राज्ञः प्रतिष्ठा संजाता। राजा तावत् अस्माकं परंपरायां भारतीय परंपरायां राजा कदापि तावत् अहिनायकः नासीत्। राजा केवलं प्रजायाः सेवकः आसीत्। In India there was only a monarchical democracy। मैं उसे monarchical democracy कहता हूँ। हमारे यहाँ monarchical democracy थी जहाँ पर कि ये कहा जाता था कि नियमेश विमार्ग प्रस्थितान अर्थदंड।
हे राजन, आप हाथ में दंड लेकर के ये गलत रास्ते पर चलने वाले विमार्ग प्रस्थितान का क्या मतलब? विमार्ग प्रस्थितान माने अधर्म मार्गेण प्रस्थितान। धर्म के पालन के ही लिए राजा होता था, और वो पालन कैसे कराता था? पालन कराता था दंड से। दंड क्या था? दंडते दंडन्ते धर्म विरोधिनः येन सह दंड देव। कुलूक भट्ट कहते हैं, कुलूक भट्ट ने वहां पर देव शब्द लगाया है कि धर्म का विरोध करने वाले जिसके द्वारा रास्ते पर ले आए जाते हैं उस देवता का नाम है दंड, और उस देवता का प्रतीक भूत है राजा। तो इसलिए राजा न शास्ति प्रजा अपितु दंड शास्ति प्रजा। ये वाक्य आप कहीं नहीं पाएंगे कि राजा शास्ति प्रजा। हर जगह लिखा मिलेगा दंड शास्ति प्रजा। दंड जो है वो राज्य करता है, डंडा, और उस डंडे का प्रतीक है राजा, और राजा उस डंडे से धर्म का पालन करवाता है कचहरी के माध्यम से। उस कचहरी को दूसरी शताब्दी में शूद्र जो है अधिकरणम कहता है, उसको अधिकरणम कहता है। मनुस्मृति में उसको व्यवहार सत्र कहा गया है, लेकिन पंचतंत्रकार विष्णु शर्मा ने उसको धर्मस्थानम कहा। एक कहानी में मैंने पढ़ा कि वो आया, पकड़ा गया, तो कहा कि इसको धर्मस्थान ले चलो, यानी धर्म का निर्णय जहां पर हो। आज की कचहरी में क्या होता है? आज न वहां धर्म जाता है न धर्म का निर्णय होता है। अन्याय जाता है और अन्याय ही विजयी होकर के निकलता है। ये सब मैकाली महाराज की कृपा है। यदि हमारी न्यायालय व्यवस्था आज लागू हो जाए तो ये सारी कचहरियां समाप्त हो जाएं, क्षण भर में समाप्त हो जाएं, उनकी कोई जरूरत नहीं है। खैर, वो एक दूसरा अवान्तर विषय है, मैं शायद कुछ ज्यादा ही बोल रहा हूं। मैं अपनी बात यही समाप्त करूंगा भैया। अंत में केवल ये निवेदन करूंगा मित्रों कि हमारे यहाँ अपार साहित्य लिखा गया, धर्म पर इतना लिखा गया, इतना लिखा गया, इतने प्रकार से लिखा गया। हमारा कोई भी शास्त्र ऐसा नहीं है जो कि धर्म को नियामक मान करके, धर्म को साक्षी मान करके, या धर्म की जो है प्रतिष्ठा न करके आगे बढ़ रहा हो। हर एक शास्त्र को आप पढ़िए, किसी न किसी रूप में धर्म वहां आ जाता है, और उस धर्म का जितना संक्षिप्त, स्वीकरणीय, निर्विवाद स्वरूप भगवान श्री कृष्ण ने गीता में दिया, उससे बड़ा कोई धर्म आज तक विश्व में आया ही नहीं। और मैंने जो कुछ गीता पढ़ करके सीखा है मित्रों, मैं बता रहा हूं कि गीता का निचोड़ केवल 5 वाक्यों में है। भगवान कृष्ण कहते हैं कि बेटे, ये 5 चीजें यदि आत्मसात कर लो तो न तीर्थ जाने की जरूरत है, न कर्मकांड करने की जरूरत है, और बहुत ज्यादा जो है उलझने की जरूरत है। तुम हमारे पास हो, तुम हमारे हृदय में हो, तुम्हारी मुक्ति का द्वार खुला है। बस ये 5 चीजें कर लो। क्या है वो 5 चीजें? नंबर 1, आत्मा की अनित्यता। 80% फजीहत जो दुनिया की हो रही है इस बात पर, इस गरूर में कि मैं अमर हूं, ये मरने वाला है, इसको मार के तब मरूंगा, यही सारे कलह का कारण है। तो पहला तो यह है, गीता सिखाती है कि आत्मा को अजर अमर समझो और इस शरीर को क्षणभंगुर समझो। यह मुक्ति का पहला द्वार है। दूसरा द्वार क्या है? दूसरा द्वार है स्थित प्रज्ञ होना। अपनी सारी शक्तियों को बाहर उसको एब्यूज मत करो, उसका जो है सदुपयोग करो, उसको अपने भीतर करो, और कच्छप वृत्ति से अपना जीवन व्यतीत करो। जैसा महाकवि रसखान ने लिखा है कि सुनिए सबकी कहिए न कछु, रहिए इमिवा भव बागर में। सबकी सुनिए लेकिन स्वयं मत कहिए, उलझिए नहीं। स्थित प्रज्ञता ये दूसरा दरवाजा है। तीसरा दरवाजा है अनासक्त कर्म। अब ये इसमें भक्ति और ज्ञान भी है, उसको मैं छोड़ता हूं। सबसे ज्यादा प्रधान उसमें कर्म है, क्योंकि हम कर्मलोक में पैदा हुए हैं। इसलिए भगवान कहते हैं
कि 90% लोग चूंकि गृहस्थ हैं, इसलिए कर्मयोग को ही बताना ज्यादा जरूरी है। तो कर्मयोग से हमको तुम प्राप्त कर सकते हो बड़े आराम से। बस इतना थोड़ा परिवर्तन कर लो अपने कर्म में कि फल की आशा से कर्म मत करो। कर्म करो, अपना कर्तव्य मान के करो, जैसे मैं करता हूं। मेरी आज्ञा से हवा चलती है, मेरी आज्ञा से अग्नि में ताप है, मेरी आज्ञा से सूर्य चंद्र उदित होते हैं। फायदा मुझे कुछ नहीं है, केवल संसार चलता रहे, केवल इसलिए मैं सब कुछ करता हूं। एक क्षण भी अर्जुन यदि मैं बंद कर दूं अपना सारा काम, तो उसी समय प्रलय हो जाएगी, क्षण भर में प्रलय हो जाएगी। तो जिसको तुम समझ रहे हो कि सारे ग्रह कर रहे हैं, वो वस्तुतः मैं कर रहा हूं। ये मेरा सारा काम है, और उन ग्रहों के माध्यम से फिर सारी दुनिया काम कर रही है। सूर्योदय होता है तो सारा संसार काम करने लगता है। सब एक दूसरे से जुड़े हुए हैं। तो तीसरा काम यह है कि अनासक्त कर्म, इसको समझ लो। सारे बंधन का मूल कारण जो है, ये आसक्तिपूर्ण कार्य है, स्वार्थ वृत्ति से किया गया कार्य है। ये सारे बंधनों का मूल है। ये तीसरा है। और चौथी चीज जो है, कृपा करके आसुर कर्म और दैव कर्म, आसुरी संपत्ति और दैवी संपत्ति का अंतर समझ लो। दैवी संपत्ति तुम्हें स्वर्ग तक ले जाएगी, और आसुरी संपत्ति के लिए 29 और लोक बने हुए हैं, वहां जाओगे अपने हिसाब से। तो उसको भी बाकायदे गिरा दिया। सामान्य पढ़ा लिखा व्यक्ति भी गीता पढ़ करके समझ सकता है। पढ़ सकता है माने अपनी समीक्षा कर सकता है, अपनी समीक्षा कर सकता है कि हम किस रास्ते पे हैं। जहां भगवान कहते हैं समय प्रिय है, समय प्रिय है, समय प्रिय है, हम कहते हैं वही 10 श्लोक अपने जीवन में उतार लो मेरे मित्र, समझ लो कि तुम्हारा मुक्ति हो गई। केवल विदेह मुक्ति होनी बाकी है, जीवन मुक्त हो गए तुम। केवल वो 10 श्लोक अपने में उतार लो कि भगवान जो कहते हैं कि वही व्यक्ति मुझे पसंद है, क्या मैं उनको पसंद हूं कि नहीं। सोने के पहले स्मरण कर लिया करो, मुक्ति तुम्हारे हाथ में है। मेरा एक आलेख है, मुक्ति मेरी मुट्ठी में है, तो उसमें मैंने इसे एक्सप्लेन किया है। और अंतिम है अध्यात्म। अध्यात्म का मतलब है आत्मनि इति अध्यात्मम। ये मान के चलो कि ये सारा ब्रह्मांड मेरे भीतर व्याप्त है, सब कुछ मेरे भीतर है, और सब कुछ मुझसे व्यतिरिक्त भी है, सब मेरे भीतर भी है। मैं ही जो है संपूर्ण ब्रह्मांड का मैं निमित्त कारण भी हूं, और मैं ही उसका जो है कह लो कि व्यावहारिक कारण भी हूं। दोनों प्रकार का मेटीरियल काज भी, इफेक्टिव काज भी, दोनों मैं ही हूं। और मुझ में और संसार में कोई अंतर नहीं है। यदि इस बात को आप समझ लेते हैं तो आप समझिए कि धर्म के तत्व को आपने प्राप्त कर लिया है। बाकी धर्म का महापंडित होना, व्याख्याता होना, और जो है आगमिक प्रक्रियाओं में पूजा विधि का जो है प्रज्ञ होना, ये तो बड़ा कठिन है मित्र। सारा जीवन आपके व्यतीत हो जाएगा। एक एक मार्ग जो है इतना कठिन है। शाक्त मार्ग अलग, शैव मार्ग अलग, नृसिंह का मार्ग अलग, गणपति का मार्ग अलग, मुरुगन का मार्ग अलग। कितने मार्ग हैं, कितनी पूजा विधियां हैं। सारी जिंदगी इसी में चली जाएगी कि शौच के बाद कितनी बार हाथ मलो, कितनी बार ये करो, फिर वो यही करते रह जाओगे। लेकिन गीता को अपनाने से मैं समझता हूँ कि धर्म का मार्ग बड़ा सरल हो जाता है। मैंने बहुत समझ लिया, धन्यवाद। आचार्याः अभिराजराजेन्द्रमिश्रमहोदयाः धर्मस्य तत्त्वं निहितं गुहायाम् इति वाक्यं स्वीकृत्य गभीरं विषयम् उपस्थापितवन्तः। ते तादृशाः महान्तः भवन्ति, एतेषां यद् वचनम् अस्माभिः श्रूयते, यत् श्रुतं च अत्यन्तं मनोहरं भवति। वयं सर्वेपि अधुना कुत्र स्मः नाम कलियुगे न स्मः, प्रथमयुगः यः भवति कृतयुगे स्मः, यत्र तावत् धर्मस्य 4 पादाः इत्युच्यन्ते।
एवं साक्षात् ये च वेदविदो विप्राः ये च अध्यात्मविदो जनाः ते वदन्ति महात्मानं कृष्णं धर्मं सनातनम् इति साक्षात् भगवान् कृष्णः एव धर्मस्वरूपः इति। एवं धर्मशब्दः आपापरात् पण्डितपर्यन्तं यावत् सः शब्दः सर्वेषां तत्र जिह्वायां नरीनृत्यते इति वदन्ति। लोके तेलुगुभाषायां यः भिक्षुकः भवति बाबू धर्मं चेयण्डि इत्येव वदति। अरे धर्मं करोतु इत्येव वदति। अतः सर्वोऽपि जनः तत्र धर्मशब्दस्य व्यवहारं करोति इति आचार्याः प्रतिपादितवन्तः। तेषां कृते धन्यवादाः। अधुना अस्माकं सर्वेषामपि तत्र मान्यमान्याः भवन्ति, संस्कृतप्राणाः भवन्ति। येषां काले संस्कृतस्य विकासः महान् जातः। एवं अस्मिन्नेव विश्वविद्यालये ते कार्यं कृतवन्तः। इतः एव संस्कृतप्रचारमपि कृतवन्तः। अत्यन्तं सरलाः भवन्ति, सहृदयाः भवन्ति, दार्शनिकाः भवन्ति। आचार्याः वेम्पटिकुटुम्बशास्त्रिमहोदयाः तान् अनुरुन्धे तत्र बीजभाषणं कर्तुम्। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अस्मिन् सभाङ्गणे अध्यक्षस्थानम् अलङ्कुर्वाणानाम् अस्माकं मित्रमणीनां विद्वत्कवीनां प्रथितयशसां GSR कृष्णमूर्तिमहाभागानां तथा सौभाग्यात् बहोः कालादनन्तरम् अस्माकं मध्ये ये समुपस्थिताः सन्ति अभिराजराजेन्द्रमिश्रमहाभागाः, तेषां विषये किं वक्तव्यम् अहम् असमर्थः। ते तु भावनाप्रपञ्चस्य अधिष्ठातारः, नाम भावनाप्रपञ्चे एव ते सर्वदा वसन्ति। तेषां वाणी अतीव मधुरा भवति। प्रत्येकमपि वाक्ये तेषां भावना अभिव्यक्ता भवति। भावनाविरहितशब्दः तेषां मुखात् नायाति। अतीव विशिष्टभावुकाः महाकवयः, अतीव सहृदयाः, अतीव प्रेमिणः, सर्वेभ्यः ते स्निह्यन्ति। यदा अहम् अत्रैव विद्यापीठे बहु न्यूनवयस्कः अहमासम्, अध्यापयन्नासं, तदानीम् आरभ्य क्वचिदेकवारम् आवयोः सङ्गमः जातः। तदारभ्य प्रतिपदं माम् उत्साहयन्ति स्म, मह्यम् आशीर्वचोभिः मां वर्धयन्ति स्म। एक पोस्ट कार्ड मध्ये पंक्तिचतुष्टयमेव भवति, परन्तु तत् संस्कृतमेव अस्माकं संस्कृतरचनायाः आदर्शरूपम् आसीत्। यत् पंक्तिचतुष्टयं लिख्यमानम् आसीत् तद् दृष्ट्वा एवं खलु संस्कृतं लेखनीयम् इति एक आदर्शरूपेण वयं तेषु दिवसेषु स्वीकृतवन्तः। तानि बहूनि पत्राणि इदानीमपि मत्सकाशे वर्तन्ते एव। अतीव नाम वस्तुतः ते तदानीमेव लब्धप्रतिष्ठाः। अहं तत्र किञ्चित् अध्यापयन्नासं। तथा मेलनानन्तरं सपदि
तेषां मनसि एका प्रतिष्ठा जाता, मम विषये स्नेहो जातः इत्युक्ते तैस्तत् अक्षरमुखेन अभिव्यक्तव्यम् इति नास्ति। तत्र तेषां सहृदयता, तेषाम् उदारता, तादृशानां अस्माकं मित्रमणीनां अग्रज इत्येव अहं सर्वदा कथयामि। अग्रजानां राजेन्द्रमिश्र महाभागानां तथा श्रीनिवासराव महाभागाः ते खलु यथा समग्रसाहित्य अकाडेमी सचिवाः सन्तोपि संस्कृत अकाडेमी सचिवा इव संस्कृतसेवां कुर्वन्ति। अतः विशेषतया अस्माकं बन्धुभूताः अपि च कारणान्तरेणापि मम अत्यन्तसन्निहिताः सौभाग्यवशात् प्रायः दैशिकसामानाधिकरण्यं तैः साकं मम बहु वर्तते। एवम् अस्माकं सुरेश बाबू महाभागाः, एवं प्रोफेसर् रङ्गनाथन्, भरतभूषण, घनपाठिनः, अनन्तरम् अस्माकं दोर्बलप्रभाकरशर्मा महाभागाः उपस्थिताः सन्ति, ज्येष्ठाः। एवमेव विन्ध्येश्वरी प्रसाद मिश्रमहाभागाः वाराणसीतः विश्वनाथस्य आशिषः स्वेन साकम् आनीयैव आगताः। एवं आचार्य सत्यनारायण आचार्यः सन्ति, मम मित्रं वर्तते राघवाचार्यः, एवं मधुज्योतिमहाभागा। इदमिदानीम् इनाक् महाभागान् वयं सम्यक् जानीमः, अतः भवती अपि सुपरिचिता एव। अतः अपि च सभायां बहवः सन्ति, सर्वेषां पुरस्तात् यथोचितम् अहम् एकपदेन सभाजनं करोमि प्रणामपूर्वकं। किञ्चित् प्रास्ताविकं वक्तव्यं। यदा सेक्रेटरी महाभागः सुदेश बाबू महाभागानां मुखेन वार्तां प्रेषयन् यत् तिरुपतावेव सञ्जायमानमस्ति, अत्र भवता अन्वेतव्यमिति दूरवाणी अपि कृता तैः। तर्हि ओमित्युक्तवान्। तदा मम मनसि विचारः आसीत्, कदाचिदेकपदे अहं धर्मविषये किञ्चित् प्रयासम् अकरवं, किञ्चित् पत्रसङ्ग्रहणरूपेण तस्य संस्कृतं तदाधारेण पुनः किञ्चित् संस्कृते यत्नान्तरं कृत्वा प्रयत्नं कृत्वा किञ्चित् नूतनं किमपि आविष्कर्तव्यमिति मनसा एव प्रवृत्तः ओमित्युक्तवानपि। परन्तु तदारभ्य अनारोग्यपरम्परा पीडयति। अद्यापि अहं पूर्णतः स्वस्थो नास्मि। अतः किञ्चित् नाम अधिकं किमपि नास्ति, सामान्यमेव कोल्ड् काफ् ज्वरः इति त्रयमेव। एतावता 5 चक्राणि जातानि आण्टिबयोटिक्स् इत्यस्य। चतुर्षु मासेषु शक्तिरपि अवक्षीणा वर्तते। अतः पुनः प्रयासं तु अधिकं कर्तुं न अपारयम्। अतः भवतां सर्वेषां विशिष्य संस्कृतविद्यार्थिनां सम्मुखं क्षमायाचनपूर्वकम् अहमद्य आङ्ग्लभाषायां किञ्चित् प्रस्तौमि। यतोहि आङ्ग्लभाषा अत्र न श्रोतव्या, न वक्तव्या, न चिन्तनीया, न स्प्रष्टव्या इत्यपि कश्चन कालः आसीत्। इदानीं स कालः गतः। इदानीम् आङ्ग्लस्यैव आधिक्यम् अपि जातमिति मन्ये। तदुचित कोर्सस् अपि सन्ति इति मन्ये। अतः इदानीं तादृशेन यद्यपि परिवेशः परिवृत्तः, तथापि मम प्रतिज्ञा तु सैव प्रतिज्ञा। यतोहि तेषु दिवसेषु वयं संस्कृतं विना भाषान्तरेण व्यवहारमेव न कुर्मः इति प्रतिज्ञया वयं जीवनं यापितवन्तः। इदानीमपि एतदाधारेण अहं संस्कृते व्याख्यातुं प्रभवामि, यदि तथा कर्तुम् आदिशन्ति। कालः महान् नश्यति। तदपेक्षया लिखितं पठामि चेत् अल्पेन कालेन समग्रं प्रस्तोतुं शक्नोमि। अतः पठामि। इदानीं भवताम् अनुज्ञां स्वीकृत्य किञ्चित्
नाटकेषु अस्माकं वर्तते खलु संस्कृतमाश्रित्य इति तद्वत् आङ्ग्लमाश्रित्य इदानीं किञ्चित् वदामि। वस्तुतः एषा सेमिनार्स् मध्ये किं भवति, अतीव संक्षिप्तविषयकमपि कदाचित् गोष्ठी भवति, विषयिणी अपि गोष्ठी भवति, कदाचित् अतीव व्यापकविषयिणी अपि गोष्ठी भवति। व्यापकविषयिणी एषा गोष्ठी वर्तते। धर्मः संस्कृतवाङ्मयम् इत्युक्ते संस्कृतवाङ्मये धर्मातिरिक्तं किं वर्तते इति मम प्रश्नः। संस्कृतवाङ्मये धर्मातिरिक्तं किमपि अस्ति वा? कुत्र अस्ति इति वदन्तु। कालिदासे अस्ति वा, भवभूतौ अस्ति वा, मुरारिमिश्रे अस्ति वा, शूद्रकेऽपि अस्ति वा? अस्तु, शूद्रकमपि स्वीकुर्मः, मुद्राराक्षसेऽपि अस्ति वा? अतः धर्मातिरिक्तं किमपि नास्ति। यतः काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परिनिर्वृतये इति प्रयोजनानि बहूनि सन्ति, परन्तु परमं प्रयोजनं कान्तासम्मिततया उपदेशयुजे। उपदेशः एव अस्माकं काव्यस्य परमं प्रयोजनम् अन्ते कारिकायां वर्तते। पूर्वं ये सन्ति तानि गौणानि, परमं तु प्रयोजनम् एतदेव। तत्र उपदेशो नाम कीदृशः इति मम्मटाचार्य स्वयं वदति, रामादिवद्वर्तितव्यं न रावणादिवत् इति स्वयं व्याख्यानं करोति। काव्यस्यैव अस्माकम् उद्देश्यमेव रामादिवर्तितव्यमिति उपदेशः। उपदेशः बहुविधः, बहुप्रकारैः बहुधा कर्तुं शक्यते। रसादिमुखेन, अलङ्कारादिमुखेन, काव्यमुखेन, चमत्कारमुखेन, शब्दशय्यामुखेन, बहुमुखेन वयं किं कुर्मः? धर्मोपदेशमेव कुर्मः। अतः वस्तुतः संस्कृतवाङ्मये न केवलं तत्, अहं मन्ये अस्मिन् समग्रे संसारे प्रपञ्चे धर्म इति विषयमाश्रित्य यावान् विचारः, यावान् ग्रन्थसमुदायः संस्कृते लिखितरूपेण अक्षरबद्धरूपेण वर्तते, तावद्दूरं कस्यामपि संस्कृतौ केनापि धर्मविषये एतावान् विचारः न कृतः। भवन्तः पश्यन्तु, भवन्तः इदानीम् आङ्ग्लमपि जानन्ति, आङ्ग्लग्रन्थानपि परामर्ष्टुमपि शक्नुवन्ति, एन्सोक्लिपीडियास् सन्ति, बहुविध उपायाः सन्ति। अज्ञातमपि ज्ञातुम् इदानीं बहुविध, अज्ञातमपि ज्ञात्वा ज्ञानी इव प्रकटयितुमपि अद्यत्वे बहुविध उपायाः सन्ति। अतः तत्र सर्वत्र भवन्तः मदपेक्षया अतीव कुशलाः। पश्यन्तु, कस्यामपि संस्कृतौ एतदधिकविचारः नास्ति। कदा अस्य विचारः आरब्धः? ऋग्वेदकालात् अद्यपर्यन्तं प्रवर्तते। अपि च वेदपुरुषाः इदानीमत्र आगत्य आशीर्वचनरूपेण उक्तवन्तः, धर्मो विश्वस्य जगतः प्रतिष्ठा, तस्मात् धर्मं परमं वदन्ति। केनोक्तं? न राजेन्द्रमिश्रमहाभागेनोक्तं, महाकविना, न कालिदासेनोक्तं, न मयोक्तं, किन्तु वेदेनोक्तम्। एवञ्च वेदकालमारभ्य एष वर्तते। परन्तु स्वरूपं किम् इत्यत्र तु काठिन्यमस्ति। तत् विषये राजेन्द्रमिश्रमहाभागाः बहु उत्तमविचारान् प्रस्तुतवन्तः। तेषाम् अनन्तरभाषणं नाम, अनन्तरं यः भाषते तस्य प्राब्लम् एव। तेषां पूर्वतः भाषणं करणीयं सर्वदा, येन किञ्चित् वयमपि वक्तुं शक्नुमः। एवम् अद्य श्रीनिवासराव महाभागः बीजभाषणमिति स्वागतभाषणमित्युक्तवन्तः, ते बीजभाषणमेव कृतवन्तः। समग्रं बीजं ते उक्तवन्तः। इदानीं मया किं करणीयं न ज्ञायते, किमपि करोमि, शृण्वन्तु। The term dharma is unique in many ways. The term dharma is unique in many ways. It is a word well understood and frequently used, aptly by common people, and yet found impossible to give a straightforward definition by the scholars. It is a word which signifies the law and force of regulation
behind the movement of planets, stars, and galaxies, and yet signifies duty of any petty professional of this tiny earth. It is a word which is explained as the unseen cause behind rhythm and rhyme of the universe, and yet is explained as the unseen cause for the behavior of barber not to cut the throat of his customer while shaving. There is a very famous film on this theme. I think you know that. An old one. Okay, young people may not know. Do aankhe bara haath. While shaving. It is a word to explain which several hundreds of books of Dharmashastras, Puranas, Itihasas were written, and yet which remained unintelligible and unclear. It is a word which signified such principles, every one of which at one time or the other is clearly violated by people, and yet such violation is also cited to be signified by the term. Violation is also dharma. Ahimsa paramo dharma. Violation api dharma. Same time. It is a word which signified at one and the same time the universal principles and the sectarian principles. It is a word which defies any attempt to translate it into any other language, both Indian and non-Indian. Very difficult. You can't translate it. You can use it. Everyone knows it, but none can define it. It's a very problematic term, concept we have analyzed. According to the Sanskrit grammar of Panini, the etymology of the word dharma is as follows. It is a derivative form from root dhriyu of bhadigana, meaning either to sustain or to uphold, or to support or to wear. It is derived by adding the unadi suffix man as per the Unadi Sutra 140. Most of the commentators explaining this word show its etymology as a principle which sustains the entire cosmos, or a principle upheld by the people at large. Dharati lokan dharyate va janaihi iti dharmaha sudha on Amarakosha. It is both in the masculine and neutral gender, though its use in the masculine gender is quite frequent. It is an I-ending akaranta shabda word when it is used independently. However, sometimes when it is used in compounds, it is seen as N-ending, that is na-ending nakaranta shabda word. In the Vedic literature, however, it is used as nakaranta word even when it is used independently. This fact gives us a clue that originally the word dharma used to have both akaranta forms as well as nakaranta forms, but in due course of time, the nakaranta forms disappeared from usage in classical Sanskrit language, while being retained, of course, in the compounds. Anyway, we need not show our concern towards these peculiarities, as they do not have any bearing on its meaning. A thorough understanding of the etymology of the term dharma helps us to understand its basic and underlying character, which runs through the several shades of meanings it expresses. The sharp and enlightened intuitive mind of great Indians of yore, Maharshis, was able to see an underlying power and principle behind the order and rhythm of the cosmos. Seasons, the planets, and their movement.
the day and the night, the behavior of the animal kingdom and humans, and for that matter, behind everything in the nature. In every small and big object of the nature, there is a rhyme and rhythm, there is a system continues. You can observe it. That principle is dharma. They understood that it is that power and that principle which enabled the order and the rhythm to continue. They named it dharma on the basis of its etymology, dharati lokan iti dharma. Dharma because it sustains and upholds up the world, upholds it and holds up the worlds. Seen from this point of view, it seems very clear what dharma is and what is its nature. But it eludes definite grasp since it is an abstract idea. They also grasped the exclusive characteristics of the principle responsible for the existence and sustenance of each and every minute component of the nature around us and named them also as dharma for obvious reasons of etymological significance of the term. Etymological, see, dharma se vividhani rupani bhavitum arhanti, parantu सूक्ष्मतया भवन्तः पश्यन्ति चेत् बहु भावनापूर्वकं राजेन्द्र मिश्र महाभागाः इव भावुका भूत्वा यदि भावनापूर्वकं पश्यन्ति चेत् सर्वत्र एटिमोलॉजिकल मीनिंग नाम व्युत्पत्ति सिद्धार्थः सर्वत्र संगतो भवति. येन ध्रियते इति धर्मः, लोकः येन ध्रियते स धर्मः. कदाचित् केनापि अन्येन धृतः धर्मः, कदाचित् अन्यस्मिन् काले अन्येन धृतः, तस्मात् सोऽपि धर्मः. तद्वत् अन्वयः कर्तव्यः. सर्वत्र etymological meaning समानं भवति. To give light and heat is the dharma of the sun. To flow and soak is the dharma of water. The principle which sustains, maintains or regulates human society and its various classes also came to be known as dharma. Hence the varna dharmas, ashrama dharmas, raja dharmas, manushya dharmas and so on and so forth. Dharma is of the learned persons, dharma of the servants, dharma of various professionals, so on and so forth. It may be noticed and appreciated that in all such cases, the basic characteristic of being a power and principle of sustenance and holding up, which is reflected in the etymology of the term dharma, is common. This dynamic principle which sustains the worlds and their order is first termed as Rita in the Vedic literature. Varuna is said to be the god of the Rita. He is well known as the lawgiver and as the god of the order and cosmos and the seasons. Hence the term Rita meant the order of the worlds in the Vedic literature. Of course, the intuitive mind of Maharshis did not stop with the apprehension of this dynamic principle dharma. It saw yet another still basic and still fundamental principle which is unchangeable. Dharma is changeable, Rata is changeable, another is unchangeable in its nature, because of which the changeable regulative principle, that is dharma, continued its sway. It is termed as Satya. So there are two principles Maharshis have envisioned, that one is unchangeable reality and the other one is Nitya but changeable, Parinamishila, that is Rita. This Rita is actually able to do its duty on account of Satya only. Ritancha Satyancha.
ऋतञ्च सत्यञ्चाभियुद्धात् तपसोऽध्यजायत ततो रात्रिजायत ततः समुद्रोर्नवः समुद्रादर्नवादधी संवत्सरो आजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वसी सूर्याचन्द्रमसौ धाता यथा पूर्वमाकल्पयत् दिवञ्च पृथिवीञ्चान्तरिक्षमथो स्वाहा इति मन्त्रः. Satya is the unchangeable primordial cause of the origination, sustenance and involution of the entire universe. Whereas Rita is the changeable, that is the only changeable, but primordial principle which holds up, sustains and regulates the universe. Satyam यतोवा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति तद्विज्ञासस्व तद्ब्रह्मेति, that is satyam. Ritam is yatovyam jatani, whatever is manifested, it should have an order, it should sustain, it should perform, it should hold itself up. The Rita is responsible for that. To maintain the creation. That is the Vedic Rishi's concept of dharma. Satya is the cause of the universe. Satya is the cause of the universe, whereas Rita is the rhythm of it. In the later literature, the term Brahman replaced the term Satya, and the term dharma replaced the term Rita. However, it may be noted that both the terms dharma and Rita are frequently used in the Rig Veda, which is supposed to be the earliest Vedic text. They were used more or less as a synonymous in the post-Rig Veda Vedic literature too. But in the post-Vedic literature, that is, in the Smriti and Purana texts, use of term Rita slowly decreased and subsequently disappeared. Realization of Brahman is the liberation of moksha, whereas a rigorous and meticulous observance of dharma leads to the orderly well-being of the individual, society, and the world at large. Realization of Brahman obviously is of the nature of jnana, whereas observance of dharma is of the nature of karma. Thus, the entire life, activity, and the ends of the individual, society, and the world as a whole is placed between these two higher goals, dharma on one side and moksha on the other side. Such life, activity, and ends of the individual, the society, and the world as a whole is divided into two categories, namely artha and kama. Thus result the four purusharthas, four ends of humanity, namely dharma, artha, kama, and moksha. It may be noticed that artha and kama are fixed in between dharma and moksha, thus making a hint that artha and kama are purusharthas so long only as they do not violate the principles of dharma and remain congenial to the moksha. Thus says Bhagavan Sri Krishna that he is of the nature of such kama which does not violate dharma. Dharma viruddho bhuteshu kamosmi bharatarshabha. Thus the life is put in between karma and Brahman. Though the understanding of the nature of dharma appears to be very clear and simple on the basis of understanding the etymology of the term dharma, it is too complicated and elusive on account of the fact that it cannot be uniform and single but countlessly varied. It is not one and uniform but countlessly many and countlessly varied. Though it is one and uniform in its essential nature, it is countless and varied in its details. That is why dharma is the concept
which was discussed at length in Indian thought, Dr. Radhakrishnan says, next to the category of reality, that of dharma is the most important concept in Indian thought. On account of the varied nature of the details of the principle dharma, the term came to have several meanings. The meanings are so varied and diverse in their nature that they could not be brought under any single classification, and hence the difficulty of defining the term. P.T. Raju, in his Glossary of Indian Philosophical Terms, identifies the following meanings of the term. Dharma, law. He gives various meanings. Dharma, law, nature, rule, ideal, norm, quality, entity, truth, element, category. K.V. Ramaswamy Iyengar writes, dharma is used in so many senses that it eludes definition. It stands for nature, intrinsic quality, civil and moral law, justice, virtue, merit, duty, and morality. J.A.B. Van Buchanan writes, it is as difficult to define dharma in terms of Western thought as it is to define the term culture in Sanskrit. Yes, culture iti shabdasya Samskrite one-two word padam nasti. Vayam Samskriti iti vadamaha aparyaptam tat. And for the same reason, both are all comprising terms, including institutions, a way of thinking and living, accomplishments, characteristic of people. Heinrich Zimmer opines that the term dharma comprises the whole context of religious and moral duties, but considerable misunderstanding results from the frequent rendering of dharma simply as a religion. It is mahan dosha. Dharma iti sabdasya religion iti padena anuvadakaranam mahan dosha iti aham na vadami, kopi paschatya vidwan vadati, Zimmer vadati. Paul Mason comments, the distinction of religion and law can be justified only from the European point of view. The two notions are one in the Indian dharma. Apart from the etymology, we have yet another source to grasp the meaning of the term dharma. For our great advantage, the term is frequently used in all the divisions of Sanskrit literature, starting from the earliest work, the Rig Veda. By analyzing the contextual meaning where it is used, we can grasp its meaning in a better way. P.V. Kane, the doyen of the studies of Dharma Shastra, has exact Dharma Vishaye Ekadinatmaka Goshti. P.V. Kane 6 volumes likitavan. 6,000 pages. And Dharma Sindhu iti Lakshmana Shastri Joshi Mahabhagaha punaha 6,000 pages madhye tasya vivaranam akarshit vayam agastyavat ekadine tat sarvam achamya chuliki kartum ichhamaha. Sadhu parantu dharma vishaye chintanam kurmaha ityeva sadhu. Because Kane, once I utter his name, I lose myself. What a kind of great son of India. Alankara Shastri va bhavatu, Dharma Shastri va bhavatu. Sanskritam tasya prathamikam mukhyam nasit. Mahanubhava. Bharata Ratna P.V. Kane, the doyen of the studies of Dharma Shastra, has exactly used this method. According to him, the term dharma is used. Now I count various shades of meanings in which dharma is used as per Kane. I have not verified. Because Kane once says, I need not verify. Because I believe in Kane. In the sense of upholder or supporter or sustainer, in the Rig Veda 1:187:1 and Dasama Mandale 92.2. 2, it is used in the sense of, okay, I leave the references. They cause boredom to you. I only give the meaning. Number 2, it is used in the sense of religious ordinances. Religious ordinances, nama gruhya dharmaha.
स्नातव्यं भोक्तव्यम् एवं यजेत एतत् सर्वं विधिलिङ्ग्. That's what actually we are doing. We understand dharma means religious ordinances and rites. Yajna yagadikam tad adhikritya kriyamanam adeshadikam vaidikam va bhavatu gruhya sutradi prayuktam va bhavatu. Trutiyam tat kutra kutra asti iti aham tat parityajami. He also identifies a significant combination of words such as prathama dharma, sanata dharma ityadi prayoga compounds api santi. Dharma is used not in the sense of religious rites but in the sense of fixed principle or rules of conduct. Rigvede kvachit. Chaturtham, in the Atharva Veda, it is used in the sense of merit acquired by the performance of religious rites. Apurvamiti yat kathayamaha tadeva sayeva dharma. 6. In the Chandogyopanishad, it is used in the sense of ashrama dharmas. It states there are 3 branches of dharma. One is constituted by sacrifice, study and charity. Tapasa yajnena danena tapasa nashakena. Trayo dharma. Chandogyopanishad. Charity, that is the stage of sacrifice, study and charity for householder, grahasthasya. The second is constituted by austerities, the stage of being a hermit, that is vanaprasthasya. The third is the brahmachari, dwelling in the house of his teacher and making himself stay with the family of his teacher till the last. All these attain to the worlds of meritorious men. One who abides firmly in Brahman attains immortality. Trayo dharmaha. P.B. Kane remarks in conclusion. I think my eye is also giving trouble. It is yet to be operated. P.B. Kane remarks in conclusion that the foregoing brief discussion establishes how the word dharma passed through several transitions of meaning and how ultimately its most prominent signification came to be the privileges, duties and obligations of a man, his standard of conduct as a member of the Aryan community, as a... Oh, sorry. Okay, thank you. I didn't notice it. Oh, sorry. It is there. Prakashe satyapi kechana drashtum na shaknuvanti. Bhagavan sarvatra vartate kim drashtum shaknumah tadvat. The privileges, duties and obligations of a man, his standard of conduct as a member of the Aryan community, as a member of one of the castes, as a person in a particular stage of life. Ultimately, dharma boils down to say the privileges, duties and obligations of a man, woman also. Nowadays I should not say only man or woman, man and woman. His standard of conduct as a member of his community, as a member of one of the castes, because our dharma is, you need not bhavatbhir lajjiterna bhavyam Hindu dharma varnashramadharitaha tatra kasyapi vipratipatyarasti chet tasya dharmasya vishaye shrotum va vaktum va kopi adhikaro nasti. Varnashrama vishaye anantaram vicharam kurmah sa anya katha. Parantu varnashrama vyavastham parityajya Hindu dharmam avagacchami vaidika dharmam avagacchami iti kopi pravartate tasmai namaha. Vayam kyopi kartum na shaknumaha yatohi sa vyavastha vaidiki vyavastha vartate. Parantu tatra kopi dosho nasti. Yad dosha darshanam yad kurvanti tat sarvam brahmatmakam vartate. Tat anya vishaya. Idanim aham tatra na gacchami. So his standard of conduct as a member of his own community,
as member of one of the castes, as person in a particular stage of life. Brahmacharyashrame mama kechana dharmaः, grihasthashrame taditaraः kechana dharmaः, taditare kechana dharmaः, vanaprasthe taditare kechana dharmaः. Iti ashramam varnam jatim आश्रित्य सर्वे यथा धृता भवन्ति, सर्वे यथा मम आचरणेन यथा मम सहभागिनः मम सहयोगिनः यथा जीविता भवन्ति तथा आचरणं मम धर्मः. अल्टिमेट्लि धर्मस्य स्वरूपं तत्. नाम केन आचरणेन अहं हिंसको भूत्वा स्टन्गन् स्वीकृत्य पाठशालायां प्रविश्य मारयामि चेत् मम कम्युनिटी किं भवति? मनुष्यजातिः सः अधर्मः. कश्चित् दुःखे वर्तते चेत् मार्गमध्ये पतितश्चेत् पार्श्वे गत्वा हस्तावलम्बनं कृत्वा तस्य उपचारकरणं धर्मः. येन सः धृतो भवति. नाम धारणं येन ध्रियते, sustaining principle. How to sustain your individual self, how to sustain your society, how to sustain your community, how to sustain your own caste, how to sustain your own ashrama. That is dharma. Simple. But you can't give a definition. This is the problem is, but etymology helps. Dharanat dharma ityahu. Dharanat dharma ityahu. Beautiful concept. Then I got some explanation. It is in this sense that the word seems to be used in the well-known exhortation to the pupil contained in the Taittiriya Upanishad, speak truth, practice dharma, etc. It is in the same Satyam Vada Dharmam Chara. It is in the same sense that the Bhagavad Gita uses the word dharma in the oft-quoted verse Swadharme Nidhanam Shreyaha Paradharmo Bhayavaha. It is employed in this sense in the Dharma Shastra literature. The Manusmriti 1.2 tells us that the sages requested Manu to impart instruction in the dharmas of all the varnas. The Yajnavalkya Smriti 1.1 employs it in the same sense. In the Tantravartika also we are told that all the Dharma Sutras are concerned with imparting instruction in the adharma, in the dharmas of varnas and ashramas. Sarva dharma sutranam varnashrama upadeshe tavat upadeshitvat. Varnashrama dharma upadeshitvat. Then so it implies, Manu says that the expounders of Smritis dilate upon dharma as fivefold: Varna dharma, Ashrama dharma, Varnashrama dharma, Naimittika dharma, such as Prayaschitta, and Guna dharma. Apart from the analysis of the contextual meaning of the term dharma as understood from its usage, we have yet another source of understanding the meaning of the term, namely definitions. For example, Jaimini defines dharma as a desirable goal or result that is indicated by injunctive Vedic passages. Chodana Lakshanortho Dharma. The word Sanskrit Anglayo Tavan Klesha. अरे चोदना लक्षणार्थधर्म इत्युक्ते बहुस्पष्टतया अवगतं भवति. तस्य आङ्ग्लभाषायां लिखामश्चेत् किं लिखामि किं पठामि इति अहमेव न जानामि. किमर्थम् एषा बुद्धौ आरोपिता, किं कुर्मः, अहमपि आरोपितवान्. साधु. चोदना लक्षणार्थो धर्मः. The word dharma would mean such rights as are conducive to happiness and are enjoined by Vedic passages. Ishtasadhanata is the meaning of the injunctive suffix. Ishtasadhanata jnanam lingarthaha. Kannada defines the term as that from which results happiness and final beatitude.
अथातो धर्मं व्याख्यास्यामः यतोऽभ्युदय निःश्रेयसः स धर्मः. Harita defines it as Shruti Pramanaka based on revelation. Sabara says whatever it means to the well-being of humanity and the world at large is dharma. Sabara Swaminaha. Yayeva Shreyaskara Sayeva Dharma. Dharma Shabdena Uchyate. Yayeva Shreyaskara Sa Dharma Shabdena Uchyate. Sabara Swami. Then the Taittiriya Shruti says Dharma is the sustainer of the entire universe. People approach a person who is set in Dharma. By Dharma, one washes away all the sins. That is the mantra they have recited. Dharmo Vishwasya Jagatah Pratishtha Loke Dharmishtham Prajaha Upasarpanti Dharmena Papam Apanudati. Vishwamitra defines dharma as follows. Dharma is that performance of which is appreciated by the learned and proficient in the agamas. Adharma is that which is condemned by them. Yam aryaha kriyamanam hi samsanti agama vedinaha sadharmaha. Agama vedinaha yam samsanti sadharmaha. There are several other more or less one-sided definitions of dharma, such as ahimsa paramo dharma, anushamsyam paro dharma, acharah paramo dharma, etc., etc. In the Buddhist tradition, the term dharma stands for the whole teaching of the Buddha and for an element of existence, that is matter, mind and force. In most of the regional languages of India, two expressions are, any problem with time? How shall I do? Where I am, I do not know. Okay. The above analysis of etymology, usage and definitions of the term dharma only confirms our view that though it is easy to comprehend, it is rather difficult to define. The vast varieties of its meanings cannot be brought under one umbrella. Mackenzie Brown says, dharma is more than laws, and it is what underlies law and creates law in the universe. Basic to dharma is this view of order or law pervasive in the universe. Betty Henry, okay, quotations I avoid. Another interesting aspect of dharma is that it is divided into several divisions, such as sadharana dharmas, vishesha dharmas, sanatana dharmas, apavada dharmas, and apad dharmas, and so on and so forth. Therefore, ahimsa, which is supposed to be a very basic dharma, is also a relative concept. There is no, actually this I wanted to highlight, basic dharma. There is no what you call absolute dharma. All dharmas are only relative. Then only you can understand anything in Mahabharata. Therefore, ahimsa, which is supposed to be a very basic dharma, is also a relative concept, not applicable to all living beings in a single manner. That is why we have the saying ahimsa paramo dharma. Non-injury ahimsa, which is one of the important component of Sanatana Dharma, is quite often violated by the Kshatriyas and others. In fact, the etymological sense of the term dharma gets violated if we perceive ahimsa as an absolute dharma. This point I wanted to say. Because it is not possible for animals to sustain themselves without ahimsa. It is so to a large extent with humans too. To prepare life-saving medicines and conduct research in biological sciences, untold ahimsa on rats and rabbits is unavoidable. For Arjuna also, himsa is unavoidable in the battle of Kurukshetra. After every effort of peaceful coexistence failed, in the light of the long story narrated in the previous 5 parvans, therefore,
in these circumstances, himsa is considered to be as ahimsa. Another important sadharana dharma, sanatana dharma is to speak the truth, satyam bruyat. And my friend already quoted, satyam bruyat, priyam bruyat, na bruyat satyam apriyam. So violation is also immediately told. However, it is interesting to note that the etymological meaning of the term holds good in each and every minute shade of the meaning of the term dharma. That is sustenance. Sustenance. That is the etymological meaning. Sanatana dharmas, sadharana dharmas, dharma. Now I look back at the apparent dichotomy between sadharana dharmas and vishesha dharmas. A dichotomy I think Pashyantu dharmasya nihitam guhayam. In my opinion, the Mahabharata story and various episodes in it will be better intelligible if we consider them to be Vishesha Dharmas. However, in several of its discourses, it deals with the Sadharana Dharmas. Violation of principles like ahimsa, compassion, considerations of being teachers, grandfathers, kith and kin is held to be dharma in the context of Kurukshetra war. This is clearly one of the main teachings of the Bhagavad Gita. Coming to the point of Varna Dharmas, okay, just as ethics is classified. An interesting feature of Varna Dharmas is that more one community or caste holds responsibility towards society, the greater are the sanctions of dharma upon it. Thus, in the Dharma Shastras, the highest number of do's and don'ts are prescribed for the Brahmin community. See, sustenance is the underlying principle. So, Brahmanasya bahudharmaha, aneke dharmaha, vasutah kim uchyate? प्रसिद्धः कोटेशन् आगच्छति पश्यामः ब्राह्मणस्य तु देहोऽयं नोपभोगाय कल्पते ब्राह्मणस्य च देहोऽयं नोपभोगाय कल्पते एंड इतनी धर्म करके हमारा जीवन पूरा सत्यानाश कर दिया है थोड़ा कुछ करो उससे भी नष्ट हो जाओगे किसके लिए नष्ट हो जाओगे आपको मालूम तक नहीं है आपका तो नाश हो ही गया किसके लिए आप नष्ट हो रहे हो हमें मालूम भी नहीं है फिर भी आचार्य लोग बोलते हैं ये करो वो करो वो करो अब आप देखिए ब्राह्मणों का धर्म से क्षत्रियों का आधा से कम अब क्षत्रियों का जो भी धर्म है उससे वैश्यों का आधा से कम धर्मशास्त्र ग्रंथ देखिए आप आई एम नॉट एंड लास्ट में सूत्र का तो धर्म है ही नहीं कुछ बहुत बड़ी परंतु सर्वेषां गति समाना सस्टेनेंस धारणम धर्म फलम सर्वेषां समानम अब बोलिए ब्राह्मण ने अपकार किया या महर्षि ने उपकार किया फलचौर्यं नास्ति ब्राह्मणेन अधिक धर्म कृतः इति अधिक फलं नास्ति शूद्रेण अत्यंत सामान्य रूपेण कश्चन लघु धर्म कृतः इति तस्य धर्मस्य अपचयो नास्ति सर्वे उद्धृता एव भवन्ति सर्वे धृता एव भवन्ति इदानीं वदन्तु वर्णाश्रम धर्म विषये किं कृतं महर्षिभिः वर्णाश्रम धर्म का नाम से अनंत सुखाय च ब्राह्मणस्य च देहोऽयं नोपभोगाय कल्पते यह नेषते नोपभोगाय कल्पते इति वयं वदामः यह क्लेशाय महते प्रेत्य अनंत सुखाय च किसने देखा मरने के बाद कौन ने देखे आके हमको सर्टिफिकेट दिया मरने के बाद आपको बहुत सुख लाभ मिलता है भैया यह तो मर जाओ यह तो मरते ही रहो मैं कभी कभी मनु को बहुत निंदा कर रहे हैं मैं बहुत शुद्धित हूँ पढ़ते नहीं हैं समझते नहीं हैं क्या है मालूम नहीं है क्या नहीं मालूम नहीं है कहीं कहीं प्लेटफॉर्म से जो वोट चेजिंग के लिए जो लोग बोलते हैं वो सुनते हैं ये रिपीट करते हैं वो आप अपनी चाल के लिए आप करो
मगर आके सेमिनार्स में बोलते हैं, गंदा बोलते हैं। आपने देखा धर्म का स्वरूप देखा, धर्म का विभाजन देखा? ये धरती में मानव जाति को सस्टेन करने के लिए जो मनु ने 5000 साल से पहले जो कोड ऑफ कॉन्डक्ट दिया, आज भी वो चालू है। आपका कॉन्स्टिट्यूशन का 300 बार अमेंडमेंट किए हैं। क्या अंबेडकर जी कितने बड़े बुद्धिशाली है, प्रज्ञावान है? कॉन्स्टिट्यूशन को अमेंडमेंट करना क्या पड़ा? कर रहे हैं, कल भी करेंगे। माने वैसा मनुधर्म शास्त्र को भी अमेंडमेंट्स आ गए हैं। नो, कोड ऑफ कॉन्डक्ट तो अमेंडमेंट होता ही है, मगर ये महर्षिकृत है, उनका राग द्वेष नहीं है। वो तपोवश, मैंने अंत में यही लिखा, देयरफॉर अरेंजमेंट्स टुवर्ड्स सोशल ऑर्डर व्यवस्थास कीप ऑन चेंजिंग, social order laws will be changing according to the necessities of the society. If we carefully study the texts of Dharma Shastras in a historical perspective, it is evident that these details of Varna Dharmas went on changing periodically. In the light of the spirit of Dharma Shastras, there is every scope for throwing out the existence of Vyavastha and for bringing in a new one, provided such new should result in sustaining the society and social order. सोसाइटी को, सोशल ऑर्डर को यदि सस्टेन कर सकता है, ये विद्यमान व्यवस्था को दूर भी कर सकते हो, दूसरा व्यवस्था को भी ले आ सकते हैं। मोनार्की को हमने दूर कर दिया, डेमोक्रेसी को हमने ले आया और चल रहा है। We should remember that we require people who are totally disinterested. मगर जो लिखता है वो अंबेडकर जैसे होना चाहिए, डिसइंटरेस्टेड होना चाहिए। महात्मा है, वो सामान्य महामनीषी है, भारत रत्न सार्थक है उनमें। माने हमारा जो कॉन्स्टिट्यूशन दिया है, इतना वो गंभीरता है उसमें, तो हर एक पहलू को, हर एक छोटे छोटे मुद्दे पर ध्यान देकर उनका भी योगक्षेम यथा रक्षित होता है, उतना प्रोविजंस रखे हैं। इट्स नॉट ए इजी जॉब। Of course, there were helpers. There was a big constituent committee, and there were great people in that committee. More than 100 were there. In any case, credit goes to him. But still, if today we feel that it is inconvenient, some provision is not sufficient or inconvenient, we can change it. Even dharma can also be changed. But only thing is, the person who changes it should be disinterested. मेरे को कुछ अपक्षय हो गया, मेरे को कुछ क्षति हो गई, मैं इमरजेंसी लागू करता हूं, यह नहीं होना चाहिए। डिसइंटरेस्टेड नहीं है। डिसइंटरेस्टेड राजा आसीत्। अस्माकं दिलीपादि राजानः सर्वे कतिविध संस्कृतवाङ्मयं, तत्र किं वक्तव्यं, समयो नास्ति, दिनपूर्ति अहमेव कथयामि। We should remember that we require people who are totally disinterested and detached from the bondages of the society, who keep a distance from it and yet have in-depth vision of humanity and its welfare, whose minds are not influenced by temporary, contextual, socio-politico-economic exigencies. इनको दृष्टि में रख के कुछ ला करो, वो धर्म नहीं है। आप आसक्त अनासक्ति कर्म बोला ना, वो अनासक्त होकर समग्र प्रजा का योगक्षेम को देख के जो भी ला करो, वो धर्म हो जाता है। यही हमारा धर्मशास्त्र का तात्पर्य है। हाउ मेनी सच पीपल आर देयर इन एंड अराउंड अस, दिस क्वेश्चन डिजर्व्स टू बी पांडर्ड ओवर। इदानीं वयम् अस्माकं मध्ये महर्षयः न सन्ति, अतः कदाचिदपि रिसर्च् पत्रादि लेखनसमये यू क्रिटिसैस्, किमपि भवतां बुद्धौ अहमपि दोषक एव, परन्तु महर्षीणां विषये अपशब्दप्रयोगं, निन्दात्मकं चेष्टां न कुर्वन्तु। भवन्तः तान् अवगन्तुमपि न शक्नुवन्ति, तेषां कापि इच्छा नास्ति, कामो नास्ति,
रागो नास्ति द्वेषो नास्ति अरण्ये उपविश्य कोड ऑफ कांडक्ट लिखितवन्तः तेषां वचनानि कथम् असत्यात्मकानि भवितुमर्हन्ति प्रतारणात्मकानि कथं भवितुमर्हन्ति मानवजातेः योगक्षेमायैव भवन्ति अतः अस्माकं महर्षीणां यो मार्गः स एव मार्गः अस्माकं धर्म्यः स एव मार्गः अस्माकं क्षेमङ्करः नमस्ते किञ्चित् अधिकं समयं स्वीकृतवान् क्षमां महान् कालः अर्थात् किं भवति धर्मस्य वैशिष्ट्यं तथा अस्ति एते महाशयाः महान्तं प्रबन्धमेव उपस्थापितवन्तः बीजभाषणमिति कृत्वा कीनोट् अड्रेस् इति कृत्वा कथं तत्र सन्नाहं कृत्वा सिद्धतां कृत्वा आगतवन्तः महाशयाः इति अस्माकं महान् प्रमोदः ये शोधच्छात्राः भवन्ति भवतां सर्वेषाम् अत्यन्तम् उपयोगाय भवति तादृशाः कुटुम्बशास्त्री महोदयाः अस्मान् उद्दिश्य सम्बोधितवन्तः तेभ्यः महाशयेभ्यः हार्दान् धन्यवादान् व्याहरामः अयं तावत् कश्चन शोधप्रबन्धः एव भवति न तु शोधलेखः शोधप्रबन्धः एव भवति अधुना अहम् अनुरुन्धे अस्माकं कुलपतिवर्यान् आचार्यान् GSR कृष्णमूर्ति महोदयान् अध्यक्षभाषणं कर्तुम् श्रीमद्भ्यः गुरुभ्यो नमः। धर्मो रक्षते रक्षितः वेदोकुलो धर्ममूलं ते वेदत्रयमूर्तयस्त्रिपुरुषाः स्त्रीपुंसयोगोद्भवाः। अस्माकं ये सन्ति अत्र विद्यमानाः महान्तः सन्ति ते च स्त्रीपुंसयोगोद्भवाः भवन्ति हृदय कवयः भवन्ति अस्माकम् अभिराज राजेन्द्र मिश्र महाभागाः ते च वाणी योगेन समागताः सन्ति। कुटुम्बशास्त्रिणः विश्वकुटुम्बस्य एते अधिष्ठातारः भवन्ति परमस्वरूपाः। अस्माकम् अस्याः संगोष्ठ्याः यदा कदापि साहित्यविषये कापि गोष्ठी करणीया चेत् अस्माकं लक्ष्मीप्रदातारो भवन्ति नारायणस्वरूपाः अस्माकं साक्षात् इन्कार्नेशन् आफ् अवर् बालाजी श्रीनिवासराव महाभागाः साहित्य अकादेमी सदस्याः। एवमेव रङ्गनाथसमारम्भां सुरेशार्य मध्यमां भरतभूषणपर्यन्तां वन्दे वन्दे वेदीमिमां सभाम्। अत्र वर्तन्ते न सा सभा यत्र न सन्ति वृद्धाः इति कथयन्ति अस्माकं मान्याः प्रभाकरशर्माणः अत्यन्तं ज्ञानवृद्धाः वयोवृद्धाः कवितलजाः शतावधानिनः सहस्रावधानिनो भवन्ति समागताः सन्ति। बहुदूरात् समागताः त्रिवेणीसङ्गमात् समागताः विराज राजेन्द्रमिश्राः गङ्गातीरात् समागताः वाराणसीतः विन्देश्वरी प्रसादमिश्र महाभागाः। एवमेव अस्माकं वैदिकविश्वविद्यालये संकायप्रमुखाः शिक्षा संकायप्रमुखाः याजुलु महाभागाः धर्मस्वरूपा इमे भवन्ति। तत्र धर्मविषये किं वक्तव्यं बहु उक्तम्। अधुना तेषां वचनानन्तरम् अहं कथयामि चेत् दिवसकरनीराजनविधिरेव भवति। अतः बहु न वक्तव्यम्। अत्र भूयां समयो व्यतीयाय अधुना किमपि वदामि चेत् अयं धर्मः मम अयं धर्मः तैः अनुष्ठितः अधर्मः मया न अनुष्ठेयः। अल्पेनैव समयेन अहं वदामि। पश्यन्तु वेदः स्मृतिः सदाचारः श्रुतिशीले च तद्विदाम् आचारश्चैव साधूनाम् आत्मनस्तुष्टिरेव च अयं धर्मः मया कृतः। आत्मतुष्टिरेव धर्मः इति अन्तिमे कथितः। तदा आत्मसन्तोषः कश्चित् चोरस्य चौर्यकरणे तो सन्तोषो भवति चेत् सोऽपि धर्मः भवितुमर्हति चोरधर्मः। किन्तु तथा नास्ति। मेधातिथिः लिखति तत्र यदि चौर्यं स्वस्य धर्मः इति आत्मा सन्तुष्यति अथवा मानसिक मनः सन्तुष्यति चेत् स साक्षात् बहिरेव चौर्यं करणीयं। किमर्थं मनः नाङ्गीकरोति अत एव अन्धकारे गत्वा चौर्यं करोति। कोऽपि न पश्येति चौर्यं करोति। अयं धर्मः तथा ज्ञायते किल। तर्हि एवं रूपेण तत्र ये धर्माः सन्ति ते धर्माः सम्यक् प्रतिपादिताः सन्ति।
उपनिषत् कथा वर्तते, दकारकथा भवति। नाम त्रयः इमे ये सन्ति, कश्चन राक्षसः, कश्चन दानवः, कश्चन देवः तपः कृतवान्, दकारः आगतः। देवानां कृते दमः धर्मः, एवमेव राक्षसानां कृते दमः दया धर्मः, अस्माकं मानवानां कृते दानं धर्मः। त्यागे नैकेन अमृतत्वमानसः। यत्किमपि भवति चेत् अधुना किमपि एतत् पुष्पगुच्छं मह्यं दत्तं, एतत् यदि कदाचित् मया न स्वीक्रियते चेत् आत्मना कष्टं भवति। दातुं नेष्यते, सर्वमपि अदातुमेव इच्छन्ति, दित्सा तु न भवति। इदञ्च मानवानां धर्मः। लिव् लेट् लिव्, स्वयं जीवतु, इतरान् जीवयतु। अथैव अयं धर्मः मानवानां भवति। एतत् मानवानां धर्मं पुरस्कृत्यैव अस्माकं धर्मशास्त्रग्रन्थाः आगताः। तत्र वयं देवाः न भवामः, न राक्षसाः भवेम। किन्तु यदि तादृशी आसुरी प्रवृत्तिः भवति चेत् दया धर्मः, यदि भोगलालसा भवति चेत् दमः धर्मः। सर्वेपि भवन्तु, नाम भोगलालसा भवतु, बहु ऐश्वर्यं वर्तते, तत्र दमः नाम तत्र भवति किल। यत्कल्पवृक्षे वने प्राणानाम् उचितः तत् कथयति कालिदासः एवं कथयति। अनिलेनैव प्राणधारणं कर्तव्यम् एवं रूपेण तत् कथयति। यत्कल्पवृक्षे वने तादृश कपिश जले स्नानादिकं, यद्यपि भवति सुवर्णजले, जले शीतजले एव स्नानादिकं कर्तव्यम्। एतादृशः धर्मः भोगिनां लालसानां भवति। यदि अयं धर्मः अनुष्ठीयते चेत् धर्मो रक्षति रक्षितः। अयमेव विषयः। अत्र मन्थनप्रक्रिया आरभ्यते। अत्र समागताः सन्ति अस्मासु दयमानाः इमे मानवधर्माणाः भवन्ति। समागताः सन्ति अस्माकं ये त्रिवेणीतः समागताः, अधुना शिम्लानगरात् वसन्ति ते, अस्माकं हैमवती कविता समागता। तादृशाः इमे अस्माकम् अभिराजराजेन्द्रमिश्रमहाभागाः, अस्माकं गुरुतलजाः, कुटुम्बशास्त्रीमहाभागाः, यद्यपि नामोच्चारणं न कर्तव्यम्। एते च महान्तः भवन्ति, एतेषां भाषणम् अस्माभिः श्रूयते स्म। अत्रैव यदि एवं रूपेण यदि भाषणं कुर्वन्ति स्म, अधुना अस्माभिः एकं होरापर्यन्तं तत्र भाषणं दत्वा अस्मान् सनाथितवन्तः। अत्यन्तं बुद्धेः तत्र वैभवं प्रकटितवन्तः, तादृशाः उत्तेजितवन्तः तादृशाः अस्माकं गुरुचरणाः। एवमेव अस्माकं सन्ति श्रीनिवासराव महाभागाः, येभिः सह अस्माकं सम्बन्धः अस्माकं विश्वविद्यालयस्य, विद्यापीठस्य, केन्द्रीयविद्यापीठस्य अस्माकं अवस्थात्रयं भवति। केन्द्रीयसंस्कृतविद्यापीठं प्रथमम्, अनन्तरं राष्ट्रीयसंस्कृतविद्यापीठम्, अधुना राष्ट्रीयसंस्कृतविश्वविद्यालयः। राष्ट्रीयसंस्कृतविश्वविद्यालयस्तरे इतः पूर्वमपि एका गोष्ठी सञ्चालिता। अधुना अस्यां गोष्ठ्यां गोष्ठीद्वयं भवति, नाम एकक्रियाद्व्यर्थकरी बभूव। एवं रूपेण 2 in 1 अद्य अस्माकं गोष्ठी भवति। अनन्तरं च श्वः अस्माकं कवितलजानां कविवराणां तत्र मधुरा कविताः श्रूयन्ते। तादृशी प्रकल्पना कृता अस्माकं श्रीनिवासराव महाभागाः। ते च नाम्ना श्रीनिवासाः अस्माकं साक्षात् श्रीनिवासाः एव भवन्ति। तादृशाः अत्र समागताः सन्ति, तेषां योजनं। अतः सुरेश महाभागाः, एतेषां विषये इन्द्राः भवन्ति, सुराणाम् ईशाः किल। एते समागताः सन्ति। अस्माकं ये द्वौ स्तः सदा तत्र तत्परो भवतः, नाम कुशीलवौ, कुशलव नाम धारिणौ, नाम अत्यन्तं कुशलो भवतः रङ्गनाथन् एवं भरतभूषण महाभागाः। अस्मास्वेव मानवधर्मम् अनुसृत्य दयमानाः सन्ति। अस्माकं मधुज्योति महाभागा इराक् महोदयानां पुत्री भवति, महिला विश्वविद्यालयात्। एवं रूपेण अनेके समागताः सन्ति। अस्माकं ये संकायप्रमुखाः, विभागाध्यक्षाः, आचार्याः, सहाचार्याः, सहायकाचार्याः, अस्माकं राघवाचार्य महाभागाः, लता महाभागा, एते सर्वेपि समागत्य अस्मान् तोषितवन्तः। अस्माकं विश्वविद्यालयस्य या गरिमा भवति, इत्युक्ते 1000 छात्राः भवन्ति चेत् गुरुकुलं भवति, 1000 छात्राणाम् अन्नपानादि करोति चेत् कुलपतिः भवति। अस्माकं कुलपतेः गौरवं
विश्वविद्यालयस्य गौरवं भवन्तः अत्यन्तं दर्शितवन्तः इति महान् मोदः समागताः च अधुना पत्रसमर्पणं भवति समयस्य नाम बहुभाषिणो न ददाति लोकः इति कथयति न वा अस्माकं भवति किल रामादिवद्वर्तितव्यं रावणादि इति कथितम् एवमेव चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतश्चेन तत्स्वरूपं निरूपयति नाम तद्भवति धन्यं यशस्यम् आयुष्यं धर्म्यमिति नाट्यविषये कथयति त्रिवर्गसाधनं नाट्यमिति पुराणेषु वर्तते एतेवं रूपेण यदि भवति चेत् धर्मं विना किमपि नास्ति धर्म एव यदि मत्स्यः बहु तत्र स्वधर्मं जले स्थानं जले वासः जलवासं विहाय यदि बहिरागच्छेत् चेत् जीवति वा नैव जीवति स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अहं बहिरागच्छामि अतः मम धर्मे अहं भवामि बहुभाषणं न कर्तव्यमिति मम धर्मे अहं स्थित्वा भवतां कृते समेषां धन्यवादान् वितीर्य विरमामि। अध्यक्षाणां कृते नमस्काराः। अधुना अतिथिसम्माननं भवति, तदनन्तरं धन्यवादसमर्पणं भवति, तदनन्तरम् अग्रिमसत्रस्यापि आरम्भः भवति। छात्रझप् नास्ति, समयः नास्ति, छात्राणां भोजनकालः अपि अस्ति। अधुना तैः हास्टेल् प्रति गन्तव्यमस्ति, अतः अधुना अहम् अस्माकं कुलपतिवर्यान् अनुरुन्धे अतिथीन् तत्र सम्मानयन्तु, अभिराजराजन् मिश्रान् भवन्तः सम्मानयन्तु इति। नेक्स्ट एते महान्तः अस्माकं वस्तुतः एतत् सुदिनमेव भवति। एतादृशाः अत्र आगत्य अस्मद् विश्वविद्यालयम् आगत्य भाषणं कृतवन्तः इति चेत् अनन्तरम् अस्माकमेव आचार्याः कुटुम्बशास्त्रवर्याः विराजन्ते, तानपि तत्र सम्मानयन्तु भवन्तः। धर्मस्य विषये तादृशं व्याख्यानं दत्तवन्तः। दुर्योधनस्यापि अस्ति, जानामि धर्मं न च मे प्रवृत्तिः, जानामि अधर्मं न च मे निवृत्तिः, केनापि देवेन हृदि स्थितेन इति वदति। अतः धर्मं सर्वोपि जानाति इति स्पष्टतया तत्र उक्तवन्तः। अधुना साहित्य अकाडेमी सचिवान् श्रीनिवासराव महोदयान् सम्मानयन्तु तत्र भवन्तः। तेषां तु श्रीनिवासराव महोदयेन क्वालिटी अपेक्षते वस्तुतः। तादृशाः एव पत्रप्रस्तोतारः भवन्तु, एवं तत्र न सर्वेपि कर्तुं शक्नुवन्ति, अथापि क्वालिटी अपेक्षते। अधुना सुरेश बाबु महोदयान् सम्मानयन्तु आचार्य। तेपि हसन्मुखाः सर्वदा, ते एव अस्माकं तत्र श्रीनिवासराव महोदयानां रैट् हैण्ड् भवन्ति, ते डिप्यूटी सेक्रेटरी भवन्ति, तद्वारा सर्वमेते चालयन्ति। अहम् अनुरुन्धे अस्माकं कुटुम्बशास्त्रिवर्य महोदयान्, अस्माकं कुलपतीन् भवन्तः सम्मानयन्तु। भवन्तः अस्माकम् आचार्याः भवन्ति, आशीर्वादं प्रयच्छन्तु। तत्र अयं तावत् विश्वविद्यालयः भवदीयः एव, भवता संवर्धिता। सम्मान दोनों से हो, क्योंकि अभी स्वीकार करके बाहर से विनम्र हो गए और विजयी भवा, यशस्वी भवा। अधुना सुरेश बाबु महोदयः सम्यक् जानन्ति, ते समयं जानन्ति, धर्ममपि जानन्ति। अधुना तावत् धन्यवादसमर्पणं कुर्वन्ति।
स्वधर्मो जानन्ति एव। श्रीकान्ताय कल्याणनिधे निधेर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नमो नमः। अस्यां वेदिकायां विराजमानाः अस्य उद्घाटनसत्रस्य अध्यक्षवर्याः मान्याः परमादरणीयाः आचार्य गोल्लपल्ली श्रीरामकृष्णमूर्तिमहोदयाः, अस्य उद्घाटनसत्रस्य सत्रे बीजभाषणार्थम् अस्माकम् आह्वानम् अङ्गीकृत्य आगताः परमादरणीयाः मान्याः आचार्य वेम्पटि कुटुम्बशास्त्री महोदयाः, त्रिवेणीकवृत्ति विश्वे प्रसिद्धाः, नैकविध पुरस्कारेण सत्कृताः, एवमेव भारत सर्वकारस्य पद्मभूषण इत्यादिभिः नैकविध पुरस्कारैः सम्मानिताः परमादरणीयाः आचार्य अभिराज राजेन्द्र मिश्र महाभागाः, यम् अनुसृत्य अहं प्रेरिताः कार्यालये सर्वदा किञ्चित् कर्तुम् अस्माकं परमादरणीयाः आचार्य डॉक्टर कृतिवेण्टि श्रीनिवासराव महाभागाः अस्य कार्यक्रमस्य मूलभूताः आचार्य रङ्गनाथन् महाभागाः, एवमेव मम मित्रः डॉक्टर भरतभूषण रथ महाभागाः, शतावधानी इत्यादिभिः नैकविध पुरस्कारैः सम्मानिताः गुरुकल्पाः आचार्य दोर्बल प्रभाकर शर्मा महोदयाः, अस्यां सभायाम् उपस्थिताः गुरुकल्पाः परमादरणीयाः श्रीमन्तः चन्द्रशेखर स्वामी महाभागाः, अस्माकम् आह्वानं स्वीकृत्य आगताः श्रीवेङ्कटेश्वर वेदिक विश्वविद्यालयस्य आचार्याः श्रीमन्तः आदरणीयाः दुबूरी याजुलु महाभागाः, आचार्य सत्यनारायण आचार्य महाभागाः, डॉक्टर सोमनाथ दास महाभागाः, आचार्य शंकर नारायण महाभागाः, मम मित्रः डॉक्टर CH नागराज महाभागाः, साहित्य अकाडेम्यां मम सहकर्मचारिणः श्रीमान श्रीनिवास महाभागाः, आचार्य नारायण पूजार महाभागाः, आचार्य TV शेषात् राघवाचार्य महाभागाः, एवमेव सर्वे छात्रछात्राः। किञ्चित् वक्तुं लिखित्वा मया किञ्चित् रङ्गनाथन् महोदयः स्वयमेव कथयत् यत् धर्मपालनं करणीयः इति। Just for the convenience of all the my young friends, I want to say something. संस्कृत भाषायाम् एवं कथितमस्ति यत् धर्महीनाः कथं परिगण्यते। अत्र एवं कथितमासीत् यत् पुलाका इव धान्येषु पूर्त्यण्डा इव पक्षिषु इति। The one who and क्षम्यतां महोदयः वाराणसी नगरतः आगतः आचार्य विन्देश्वरी प्रसाद मिश्र महाभाग. It is said that the one who don't follow the dharma is to be treated like that. But though my secretary sir never allows me to speak something about what he does every day, but it is the right platform for me to say something, in spite of though he is going to show his anger upon me later. Why I need to say something here?
because it's about dharma. Because I think just for the awareness of all the young kids, I want to say all these things. Dharma would be like this. Sir always sits back in his chair till 10:30 in the night. Do you find anyone who follows the dharma in the modern days? Sir, our office time is only till 6 o'clock, but he sits back till 10:30, then only, and he is so serious and meticulous in following the duty. In fact, Sari is going to ask me explanation why the inaugural session has been extended till now. So such is the dharma, and I often bahuvaram maya kadhitam asti yat Raghuvansyam it is said that विनयाधानात् रक्षणात् भरणादपि सपिता पितरस्तासां केवलं जन्म हेतवः. बहुवारं अस्माकं सचिव महोदयेन कथितमासीत् यत् धर्मपालनं कुरु. वाट् एवर् दि अमौण्ट् दट् यु आर् टेकिङ्ग् इन् युवर् एस् इन् फार्म् आफ् salary, you try to justify that. भरतभूषण महाभागेन कथितमस्ति यत् सचिव महोदयाः संस्कृतं न जानन्ति एव इति. सा एव जानन्ति एव, सा एव. So that's why sir often instructed us to kindly promote young kids. So my only request is that all the to the young research scholars and all those things who have come here, that we have already started the book exhibition for this program. So kindly go to that books, not to buy, just to see what are the books made available from Sahitya Academy for Sanskrit, and if possible, if permits, you can buy. And one more sincere request is that we have been publishing Sanskrit Pratibha under the able editorialship of Professor Abhiraj Rajendra Mishra ji, and Abhiraj ji has made it as such a valuable journal that we are publishing only creative articles. शोधालयकः स्थानं तत्र नास्ति. अतएव hence I only request you to kindly send us articles as many as you possible by leaving a Facebook. Write something in a notebook and send us as early as possible, so that under the editorialship of our sir, we are certainly it is a right platform for you to get published all your creative articles. And ante evam vaktum shaknomi yat प्रांशुलभ्ये फले लोभाद् उद्भावरिव वामनः इव किञ्चित् वक्तुं शक्नोमि. समयाभावात् क्षम्यतां. धन्यवादः. अस्माकं सुरेश बाबु महोदयेन एवम् उक्तमस्ति, श्रीनिवासराव महोदयः अनन्तरं मम विषये कोपं प्रदर्शयन्ति इति. अस्माकं विश्वासः अस्ति ते न प्रदर्शयन्ति, ते धर्मज्ञाः भवन्ति, ते स्वयमेव अक्षिसात् कृतवन्तः अत्र किं किं चलति, यदि दूरे भवन्ति चेत् कियान् कालः जातः इति ते एवं न वदन्ति. वयं स्मः भवतां पक्षे, अतः क्लेशः नास्ति. सर्वेषां कृते धन्यवादं व्याहृत्य अधुना तु अनन्तर सेक्षन् नेक्स्ट् अनन्तरसत्रस्य प्रारम्भः जायते. छात्राः अपि किञ्चित् तिष्ठन्तु, तदपि वयं समापयामः. अस्य सत्रस्य अध्यक्षाः भवन्ति विन्देश्वरी प्रसाद मिश्र महोदयाः, एवं तत्र पर्यवेक्षकरूपेण भवन्ति आचार्याः टी वी राघवाचार्य महोदयाः, एवं तत्र सञ्चालकरूपेण सीताराम शर्मा महोदयः भवति. अत्र पत्रप्रस्तोतारः भवन्ति डाक्टर् पी वी याजुल महोदयाः, सत्राणाचार्य महोदयाः, नारायणपूजार महोदयाः. सत्राणाचार्य महोदयानां किञ्चित् गन्तव्यमस्ति इति कृत्वा ते आदौ संस्कृत एक्स्प्रेस् भवन्ति, अतः एवं भवन्ति. अनन्तरं याजुल महोदयाः, अनन्तरं नारायणपूजार महोदयाः. छात्राः किञ्चित् भवन्तः तिष्ठन्तु, भवतां तत्र अत्यन्त उपयोगाय भवति. भोजनसमयः इति तत्र सर्वेपि मां कोपेन पश्यन्ति इति अहं चिन्तयन् अस्मि. प्रातरारभ्य अत्रैव अयं स्थापितवान् इति. भवतां कृते एव अधुना विन्देश्वरी प्रसाद मिश्र महोदयाः कृपया आसनम् अलङ्कुर्वन्तु, एवं तत्र याजुल महोदयाः आसनम् अलङ्कुर्वन्तु, नारायणपूजार महोदयाः, टी वी राघवाचार्य महोदयाः, सीताराम शर्मा महोदयाः झटिति सर्वेपि तत्र आसनम् अलङ्कुर्वन्तु.
సార్ ఉపవిశం శీఘ్రం యథాశక్తి యథాకాలం సీతారాం శర్మ మహోదయ ఆగచ్చండి సార్ మీరు ఎట్లా కూర్చోండి పేపర్వా సత్రాణచర్య పివి యాజు నారాయణ सीताराम शर्मा झटिति आरम्भं करोतु अध्यापकः सन्ति सत्राणजन् ते आह्वयन् मम नास्ति अधुना अहं गच्छामि सीताराम కూర్చోండి సార్ అదో కూర్చోండి ఏం సార్ మూకం కరోతి వాచాలం పంగూం లంఘయతే గిరిం యత్కృపాతమహం వందే పరమానందమాధవం. साहित्य अकादमी एवं राष्ट्रीय संस्कृत विश्वविद्यालयः एतयोः द्वयोः संयुक्त तत्त्वावधाने समायोजिता कार्यक्रमः अयम्. एकदिवसीय धर्मः संस्कृत साहित्यम् इति विषयकः परिसंवाद कार्यक्रमः. तत्र उद्घाटनकार्यक्रमे बहून् विषयान् वयं श्रुतवन्तः. विद्वद्भिः बहवः विषयाः प्रतिपादिताः सन्ति. तस्मिन्नेव क्रमे व्याख्यानपरम्परायां वयम् अत्र समागताः स्मः. प्रथमसत्रं भविष्यति इदं. तत्र समागताः सन्ति वाराणसीनगरात् विन्ध्येश्वरी प्रसादमिश्रमहोदयाः, ये च विश्वप्रसिद्धसंस्कृतलेखकाः सन्ति, साहित्यविमर्शकाः सन्ति.